ओम नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशांताय दक्षिणामूर्तये नमः। वागर्थाविव संप्रक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ। श्री गुरुभ्यो नमः। केंद्रीय संस्कृत विश्वविद्यालयस्य राजीव गांधी परिसरः बहुविधान शास्त्र संबद्धान कार्यक्रमान आयोजयति इति प्रसिद्धमेव अस्ति। तत्र च अन्यतमः कार्यक्रमः अस्ति वाक्यार्थस्य कार्यक्रमः। वाक्यार्थ परिषद इति नामना एका परिषद अत्र प्रतिष्ठापिता वर्तते। अस्य शैक्षिक सत्रस्य प्रथमं अधिवेशनम् अद्य अत्र सभायां इदानीं प्रचलिष्यति। अत्र सभायां परिसरस्यास्य निदेशकवर्याः आचार्याः हंसधर झावर्याः समुपस्थितास्सन्ति। ते आध्यक्ष्यं वहन्ति। एवं अत्र सभायां मीमांसा विभाग प्राध्यापकाः डॉक्टर वेंकटेश ताताचार्यवर्याः, एवं व्याकरण विभागीया डॉक्टर शिवकुमारीवर्या, एवं ज्योतिष विद्याशाखीयः डॉक्टर ब्रिजेश पाठकवर्यः वाक्यार्थम् उपस्थापयन्ति। अतः तानहं प्रार्थये कृपया मञ्चमलं कुर्वन्तु इति। सभायाः अस्याः अनुवर्तनार्थं सभाध्यक्षाणाम् अनुमतिं व्याचे। सर्वत्र कार्यक्रमेषु निर्विघ्नपरसमाप्त्यर्थम् आदौ मङ्गलाचरणमिति भविष्यति भवति च। अद्य सुधन्वा लौकिकमङ्गलगानेन तत्र मङ्गलाचरणं सम्पादयति। तव दासोऽहं तव दासोऽहं तव दासोऽहं दशरथे तव दासोऽहं तव दासोऽहं तव दासोऽहं दशरथे वर मृदु भाष विरहित दोष वर मृदु भाष विरहित दोष नरवर वेश दशरथे नरवर वेश दशरथे नरवर वेश दशरथे तव दासोऽहं तव दासोऽहं तव दासोऽहं दशरथे सरसि जनेत्र सरसि जनेत्र परम पवित्र सरसि जनेत्र परम पवित्र
सुरपति मित्र दशरथे सुरपति मित्र दशरथे तव दासोहम तव दासोहम तव दासोहम दशरथे घन समनील मुनि जनपाल घन समनील मुनि जनपाल कनक दुकुल दशरथे तव दासोहम तव दासोहम तव दासोहम दशरथे आगम विनूत राग विरहित आगम विनूत राग विरहित त्यागराजनुत दशरथे त्यागराजनुत दशरथे तव दासोहम तव दासोहम तव दासोहम दशरथे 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 मंगलाचरणं कृतवते सुधन्वने साधुवादाः वाक्यार्थपरिषत् इति या परिषद् वर्तते तया बहुभ्यः वर्षेभ्यः परिसरेस्मिन् अधिवेशनानि समायोज्यमानानि वर्तन्ते यद्यपि छात्राणाम् उपकाराय छात्रेषु शास्त्रार्थकौशल अभिवृद्ध्यर्थञ्च अत्र एतानि अधिवेशनानि समायोज्यन्ते तथापि अस्मिन् वर्षे तत्र स्थलादीनां तत्र सुष्ठु व्यवस्था इदानीं तावत् तथा नास्ति इत्यतः यावत्पर्यन्तं सा व्यवस्था भवति तावत्पर्यन्तम् अत्रैव सभास्थाने अधिवेशनस्य आयोजनं करणीयम् इति चिन्तितम् अतः आचार्यच्छात्राः अस्य अधिवेशनस्य उपयोगं प्राप्तुम् अर्हन्ति एतादृशस्य वाक्यार्थपरिषदः अधिवेशनस्य आध्यक्ष्यं वहन्ति निदेशकवर्याः प्रायः प्रत्यधिवेशनम् एकैकः ज्येष्ठः अध्यापकः अत्र आध्यक्ष्यं वहति इति अस्ति अत्र च प्रथममधिवेशनमस्ति तत्रापि निदेशकवर्याः समुपस्थितास्सन्ति इत्यतः ते अत्र अस्य अधिवेशनस्य आध्यक्ष्यं वहन्तः वर्तन्ते ते अत्र समुपस्थितास्सन्ति अतः तेभ्यः अहं वाक्यार्थपरिषत्पक्षतः स्वागतं व्याहरामि परिषदः परामर्शकान् चन्द्रकान्त आचार्यान् चन्द्रकान्तवर्यान् प्रार्थये पुष्पगुच्छप्रदानेन तेषां स्वागतं कुर्वन्तु इति एवं मीमांसाविद्याशाखापक्षतः वाक्यार्थस्य उपस्थापनं कुर्वन्ति डाक्टर् वेङ्कटेशताताचार्यवर्याः अतः तेभ्यः अवसरेऽस्मिन् स्वागतं व्याहरामः तत्र गणेशीश्वरभट्टवर्यान् प्रार्थये संयोजकान् वाक्यार्थपरिषदः संयोजकान् आचार्यन् गणेशीश्वरभट्टवर्यान् प्रार्थये तेभ्यः पुष्पगुच्छप्रदानेन स्वागतं कुर्वन्तु इति एवं व्याकरणविद्याशाखापक्षतः वाक्यार्थस्य उपस्थापनं भविष्यति तत्र च शिवकुमारी डाक्टर् शिवकुमारी कटूरीवर्या वाक्यार्थस्य उपस्थापनं करोति अतः ताभ्यः अवसरेऽस्मिन् स्वागतं व्याहरामि पुष्पगुच्छप्रदानेन
स्वागतम। एवं अन्ते ज्योतिष विद्या शाखा पक्षतः ब्रजेश पाठकवर्याः डॉक्टर ब्रजेश पाठकवर्याः वाक्यार्थम् उपस्थापयन्ति, तेभ्यः अपि स्वागतम्। डॉक्टर विजयानंद अडिगवर्यान् प्रार्थये अत्र पुष्पगुच्छ प्रदानेन स्वागतं कुर्वन्तु इति। साक्षात् वाक्यार्थस्य उपस्थापनम् इदानीम् आरभ्यते। तत्रादौ धर्मलक्षणलक्ष्यम् इति विचारम् अधिकृत्य वाक्यार्थम् उपस्थापयन्ति मीमांसा विद्याशाखा विद्याशाखायां सहाचार्याः डाक्टर् वेङ्कटेश ताताचार्यवर्याः, अतः तानहम् अनुरुन्धे। पारावारपयो विशोषणकला पारीणकालानलज्वालाजालविहारहारिविशिखव्यापारघोरक्रमः सर्वावस्थसकृत्प्रपन्नजनता संरक्षणैकव्रती धर्मो विग्रहवान् अधर्मविरतिं धन्वी सतन्वीतनः। मान्याः अस्माकं निदेशकवर्याः अत्र वाक्यार्थम् उपस्थापयितुम् उपस्थिताः ब्रजेशपाठकमहोदयाः, शिवकुमारी काटूरीमहोदयाः, अन्ये च वाक्यार्थपरिषदः पदाधिकारिणः विद्वांसः, अन्ये विद्वांसः छात्राश्च यथा योग्यं भवतां समेषां वन्दनानि अभिनन्दनानि च समर्पयामि। इदानीमहं मीमांसाशास्त्रे धर्मलक्षणलक्ष्यम् इति अस्मिन् विषये यथामति वाक्यार्थं प्रस्तौमि। अयं विषयः कुतः चितः इत्युक्ते, धर्मलक्षणम् इति तु सूत्रादारभ्य विचार्यमाणमस्ति। महर्षेः जैमिनेः सूत्रमस्ति चोदनालक्षणोऽर्थो धर्मः इति, तस्य अर्थविवरणरूपेण परिष्काराः अपि प्रवृत्ताः। परन्तु पूर्वं लक्ष्यनिर्धारणम् अकृत्वा लक्षणं निर्धारयितुं न शक्नुमः इत्यतः लक्ष्येऽपि ग्रन्थकाराणां मतभेदस्य दृश्यमानत्वाच्च धर्मलक्षणलक्ष्यम् इति अयं विषयः मया स्वीकृतः अत्र वाक्यार्थे उपस्थापयितुम्। प्रथमतः मीमांसाशास्त्रम् इति विशिष्य अस्वीकृत्य धर्मः इति पदेन लोके कः अर्थः गृह्यते इति चिन्तयामश्चेत्, तत्र न्यायशास्त्रे अपूर्वमेव विहितकर्मजन्यः निषिद्धकर्मजन्यः विहितकर्मजन्यः धर्मः इति। प्रसङ्गात् अधर्मस्यापि विचारः अत्र भवति, निषिद्धकर्मजन्यः अपूर्वविशेषः अधर्मः इति उच्यते। तत्र आत्मसमवेतः सः गुणः, परन्तु तस्य मीमांसकैः उच्यमानस्य धर्मस्य च सम्बन्धः अस्ति। मीमांसकैः यागादिक्रियाधर्मः इति उच्यते, ब्रह्महत्यादिक्रियाः अधर्मः इति उच्यन्ते। अपूर्वात्मकस्य धर्मस्य गुणभूतस्य अस्य च जन्यजनकभावसम्बन्धः अस्ति। अतः धर्मशब्दव्यवहारः तत्र लक्षणया उपपादयितुं शक्यते, तत्र क्लेशः नास्ति। सः व्यवहारः लाक्षणिकः उत मुख्यः इति विचारः पुनः कर्तव्यः भवति, इदानीं तत्र न प्रविशामि। इतोपि व्यापकरूपेण पश्यामश्चेत् आस्तिकानां नास्तिकानाञ्च दर्शनानि स्वीकृत्य पश्यामश्चेत्, धर्मः इत्युक्ते श्रद्धेयार्थः इति सामान्यपदं धर्म प्रयोक्तुं शक्यते। चैत्यवन्दनादिः धर्मः इति बौद्धादयः वदन्ति, यागादिः धर्मः इति वैदिकाः वदन्ति। तर्हि उभयसाधारणतया किं पदं प्रयोक्तुं शक्यते इत्युक्ते श्रद्धेयार्थः इति। श्रद्धेयार्थः इति किम् अभिप्रेतं? यत्
यस्य साधनत्व इष्ट साधनत्वं लौकिकेन उपायेन न गम्यते अलौकिकेन केनचित् उपायेन गम्यते सः अर्थः भवति श्रद्धेयार्थः इति। चैत्यवन्दनादेः इष्टसाधनत्वं न प्रत्यक्षादिना गम्यते एवमेव यागादेरपि इष्टसाधनत्वं प्रत्यक्षादिना न गम्यते तत्र बौद्धागमः प्रमाणं भवति अत्र च वेदः प्रमाणं भवति तस्मात् उभयोः अपि लौकिकेन उपायेन इष्टसाधनत्वं न गम्यते अलौकिकेन उपायेन गम्यते इत्यतः श्रद्धेयार्थत्वम् इति। परन्तु यदि वस्तुतः तस्य चैत्यवन्दनादेः धर्मत्वं वक्तव्यं तर्हि इष्टसाधनत्वं वक्तव्यम् इष्टसाधनत्वं साधनीयं तन्न सिध्यति इत्यतः वैदिकैः तस्य धर्मत्वं निराक्रियते चैत्यवन्दनादेः धर्मत्वं निराक्रियते। तत्तु संक्षेपेण वदामि कुतः चैत्यवन्दनादेः धर्मत्वं नास्ति इति। इष्टसाधनत्वं कथं ज्ञायतां बुद्धागमेन ज्ञातव्यम् इष्टसाधनत्वं तच्च पौरुषेयं वचनं भवति पौरुषेयं वचनं अर्थं बुद्ध्वा शब्दरचना इति रीत्या रचितं भवति तर्हि अर्थबोधाय अन्यत् किञ्चित् प्रमाणम् एष्टव्यं येन आगमः प्रणीतः तेन आगमार्थज्ञानाय अन्यत् किमपि प्रमाणम् एष्टव्यं तादृशञ्च प्रमाणं किमपि नोपलभ्यते प्रत्यक्षादिकम् इत्यतः तस्य वचनस्य सत्यत्वं वक्तुं न शक्यते पौरुषेयत्वात्। तर्हि वेदेन यः अर्थः बोध्यते सोऽपि तु यागादेः स्वर्गादिसाधनत्वरूपः अर्थः अन्येन प्रमाणेन नैव गम्यते तस्मात् कथं यागादेः इष्टसाधनत्वप्रयुक्तं धर्मत्वम् इति प्रश्नः भवति। तत्र इदमुच्यते वेदस्तु अपौरुषेयः तत्र तदर्थम् अपौरुषेयत्वं साधनीयं भवति तत्पृथगधिकरणे वेदस्य अपौरुषेयत्वं साधितम् अपौरुषेयेण वेदेन यः अर्थः बोध्यते स तु वास्तविकः एव भवितुमर्हति कुतः अप्रामाण्यं ज्ञानस्य दोषाधीनं भवति दोषाभावे तु अप्रामाण्यं न भवितुमर्हति इत्यतः वचनेषु अप्रामाण्यं च पुरुषद्वारा एव सङ्क्रान्तं भवति पुरुषस्य भ्रमप्रमादादिना विप्रलिप्सया च विप्रलिप्सया भ्रमेण च शब्दे दोषः सङ्क्रान्तः भवति इदं तावत् पौरुषेयवचने एव सम्भवति पौरुषेयेतरवचने तु पुरुषप्रयुक्तदोषाणाम् असङ्क्रमात् प्रामाण्यं भवति इत्यतः वेदोक्ते अर्थे असति बाधे प्रामाण्यं स्वीकर्तव्यं बाधस् यथा वा अग्निहोत्रात् स्वर्गः भवतीति प्रमाणान्तरेण न ज्ञायते इति आक्षिप्यते तथैव किम् अग्निहोत्रात् स्वर्गः न भवति इति प्रमाणान्तरेण निश्चीयते वा न निश्चीयते तस्मात् बाधोपि नास्ति इत्यतः प्रामाण्यं स्वीकर्तव्यमेव भवति। एवं रीत्या स्वर्गकामो यजेत इत्यादि वाक्यजन्यं ज्ञानं प्रमाणम् इति सिध्यति तथा च इष्टसाधनत्वात् स्वर्गादि इष्टसाधनत्वात् यागादेः धर्मत्वम्। इदानीं साक्षात् यत्र विवादः तत्र आगच्छामः बहुविधानि कर्माणि सन्ति यथा दर्शपूर्णमासादिः तत्र स्थूलरूपेण पश्यामश्चेत् निषिद्धांशः कोऽपि नास्ति भावनायाः अंशत्रयम् इति वदन्ति करणम् इति कर्तव्यता साध्यम् इति त्रिष्वपि अंशेषु निषिद्धः अंशः कोऽपि नास्ति साधनीभूतः यागः सः विहित एव तत्र निषेधः न प्रवर्तते फलांशे फलं तु स्वर्गः स्वर्गस्तु न निषिद्धः इति कर्तव्यता प्रयाजादिः तत्रापि निषेधः नास्ति। द्वितीयः यत्र इति कर्तव्यतांशे निषेधप्रवृत्तिशङ्का भवति निषेधः प्रवर्तते इति न वदामः निषेधप्रवृत्तिशङ्का भवति यथा ज्योतिष्टोमादिः ज्योतिष्टोमे अग्निशोमीयं पशुमालभेत इति पश्वालम्भः विहितः अस्ति तत्र न हिंस्यात् सर्वा भूतानि इति निषेधः प्रवर्तते चेत् तत्र इति कर्तव्यतांशे निषेधस्य प्रवृत्तत्वात्
तस्य इति कर्तव्यता तस्य इति कर्तव्यतांशस्य अधर्मत्वं स्यात् इति शङ्का जायते। तृतीयः श्येनादिः यत्र फलांशे निषेधः प्रवर्तते। श्येनादिः श्येनादयः केचन यागाः तादृशाः सन्ति अभिचारकर्माणि इति उच्यन्ते। तैः कर्मभिः वैरिमरणानुकूलव्यापारात्मकं फलं जायते। वैरिमरणात्मकव्यापारश्च प्राणवियोगानुकूलव्यापारत्वात् हिंसा भवति न हिंस्यात् सर्वाभूतानि इति निषेधविषयत्वं तत्र भवति। परन्तु इयं या हिंसा अस्ति सा विहिता नास्ति इत्युक्ते फलांशोपनिपातिनी इयं हिंसा भवति। फलं तु यद्यपि विधौ बुध्यते विधिवाक्यजन्यशाब्दबोधविषयः भवति फलं परन्तु विधिविषयः इति नोच्यते। ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्यात् स्वर्गसम्पादनीयः इति तु बोधः न भवति। तस्मात् यथा फलं विहितं न अत्र स्वर्गादिफलं विहितं न भवति तद्वदेव अभिचारात्मकं फलमपि विहितम् इति न वक्तव्यं। तथा च तत्र यद्यपि विधिवाक्यजन्यशाब्दबोधविषयत्वं भवति परन्तु विहितत्वं नास्ति इति तेन किमायातम् इत्युक्ते यत्र विधिविषयत्वम् अस्ति तत्र निषेधः न प्रवर्तते। यतः न हिंस्यात् सर्वाभूतानि इति सामान्यनिषेधः विशेषशास्त्रञ्च सामान्यशास्त्रस्य स्वविषये बाधकं भवति। अग्निशोमीयं पशुमालभेत इति विशेषशास्त्रमस्ति तस्मात् तेन शास्त्रेण विहितत्वात् अग्निशोमीयपश्वालम्भने न हिंस्यात् सर्वाभूतानि इति सामान्यशास्त्रं न प्रवर्तते तस्मात् तत्र अधर्मत्वम् इति वक्तुं न शक्यते। परन्तु यत्र विधिः न प्रवर्तते केवलं निषेधः प्रवर्तते यथा ब्रह्महत्यादौ तत्र तु अधर्मत्वमेव भवति। तद्वदेव श्येनयागादिजन्ये अभिचारेऽपि विधिः न प्रवर्तते निषेध एव प्रवर्तते इत्यतः तत्रापि फले अधर्मत्वं भवति। अस्तु श्येनजन्यस्य फलस्य अधर्मत्वम् अस्तु श्येनयागस्य किम् इति प्रश्नः भवति धर्मत्वं वा अधर्मत्वं वा इति। तत्र त्रिविधं मतं दृश्यते भाष्यकाराणां किञ्चिन्मतं वार्तिककाराणां किञ्चिन्मतं खण्डदेवाचार्याणाम् अन्यन्मतम् इति त्रैविध्यं दृश्यते। तदेव विशिष्य उपपादयितुम् इयं पीठिकारूपेण इयं पीठिका उपस्थापिता। तत्र भाष्यकाराः किं वदन्ति उभयमिह चोदनया लक्ष्यते चोदनालक्षणोऽर्थो धर्मः इति धर्मलक्षणसूत्रस्य व्याख्यानावसरे ते वदन्ति उभयमिह चोदनया लक्ष्यते अर्थः अनर्थश्च। तत्र अनर्थः धर्म उक्तो मा भूदित्यर्थग्रहणम् इति यदि चोदनालक्षणः धर्मः इत्येव धर्मलक्षणम् उच्येत चोदनाशब्देन चोदना क्रियायाः प्रवर्तकं वचनं चोदना इति उच्यते चोदने इति क्रियायाः प्रवर्तकं वचनम् इति। तत्र क्रियायाः प्रवर्तकं वचनं ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यपि वर्तते अथवा सोमेन यजेत इति उत्पत्तिवाक्यं स्वीकुर्मः एवं श्येनेनाभिचरन् यजेत इत्यपि वर्तते तर्हि श्येनयागोऽपि चोदनालक्षणः ज्योतिष्टोमोऽपि चोदनालक्षणः लक्षणं नाम प्रमाणं चोदना विधिवाक्यं लक्षणं प्रमाणं यस्य सः चोदनालक्षणः इति उभयविधोऽपि यागः यः फलांशेन अनर्थजनकः यस्तु अनर्थजनको नास्ति उभयविधोऽपि यागः चोदनालक्षण एव अस्ति। तत्र अनर्थः श्येनादिः धर्मः मा भूदिति अर्थग्रहणम् इति अर्थग्रहणस्य प्रयोजनं दर्शितम्। एतेन भाष्यकारस्य किम् अभिप्रेतम् इत्युक्ते श्येनादिः न धर्मः इति अभिप्रेतं परन्तु सः अधर्मः इत्यपि नोक्तं श्येनादेः अधर्मत्वमपि भाष्यकारेण स्पष्टं नोक्तं। कः अनन्तरं प्रश्नः कृतः कोऽर्थः यः निःश्रेयसाय निःश्रेयसम् इति पदेन अत्र
अभ्युदय साधारण अर्थ ग्राह्य निःश्रेयसो नाम केवल मोक्ष न ग्राह्य यहाँ निःश्रेयसाय यथा ज्योतिषोमादि कह अनर्थ यहाँ प्रत्यवायाय यथा श्येन वज्र इषु इत्येवमादि उच्यते। तदनन्तरं तैरेव पुनः प्रश्नः कृतः कथं पुनरसौ अनर्थः कर्तव्यतया उपदिश्यते इति। यदि श्येनादिः अनर्थः तर्हि कथं कर्तव्यतया उपदिश्यते इति। एतस्य उत्तरवाक्यमस्ति नैव श्येनादयः कर्तव्या विज्ञायन्ते इति। अत्र क्लेशः आगतः नैव श्येनादयः कर्तव्याः विज्ञायन्ते इति कथं भाष्यकारेण उक्तं। यतः तैरे इदं वाक्यं तर्हि शेनेनाभिचरन् यजेत इति इदं वाक्यं किं कर्तव्यताबोधकं वाक्यं नास्ति वा? लक्षणस्य अतिव्याप्तिः शेने कथम् उपपादनीया? चोदनालक्षणत्वादेव अतिव्याप्तिः उपपादनीया, तत्र अर्थपदेन व्यावृत्तिः कर्तव्या, अतिव्याप्तेः वारणं कर्तव्यं। तत्र अतिव्याप्ति उपपादनावसरे चोदनालक्षणत्वं शेने स्वीकृतं, तर्हि अनेन किञ्चित्तु विधीयते। किं विधीयते? शेनं विहाय अन्यत् किमपि विधेयं तु नास्ति। तस्मात् नैव श्येनादयः कर्तव्याः विज्ञायन्ते इति वाक्यं समञ्जसं न भवति इति मत्वा वार्तिककारैः तत्र वाक्यस्य छेदः कृतः। कथं पुनरसौ अनर्थः कर्तव्यः विज्ञायते इति प्रश्नः, तस्य उत्तरं नैव, तावदेव नैव अनर्थः कर्तव्यः विज्ञायते इति भावः। नैव अनर्थः कर्तव्यः विज्ञायते इत्यस्य अयमभिप्रायः, यस्तावदनर्थः सः न कर्तव्यतया विज्ञायते। अनर्थः कः? फलमेव अनर्थः। यः निषिद्धः स एव अनर्थः। निषिद्धं तु फलमेव। विहितविषये वस्तुतः शेनयागः एकः सोमयागः भवति, तत्र तु करणांशे कापि हिंसा नास्ति, भवति चेदपि इति कर्तव्यतांशे अस्ति इति मन्यते चेदपि विहितविषये तु निषेधः न प्रवर्तते। तस्मात् शेनयागः स्वरूपेण अनर्थो नास्ति, तत्फलम् अभिचारः अनर्थः भवति इति। तर्हि नैव, नैव नाम नैव अनर्थः कर्तव्यतया विज्ञायते इति। तदग्रे शेनादयः कर्तव्या विज्ञायन्ते इति, नाम शेनादयो हि कर्तव्याः विज्ञायन्ते, न तु अनर्थः, तत्फलरूपः अनर्थः नैव कर्तव्यतया विज्ञायते। यो हि हिंसितुमिच्छेत् तस्यायमभ्युपायः इत्येवमर्थः अयम् उपदेशः इति। तत्र हिंस्यात् इति विधिः नास्ति, यो हि हिंसितुम् इच्छेत् तस्य अयम् अभ्युपायः। हिंसाविषये तु इदं किमर्थम् उच्यते? फलांशे विधिर्नास्ति इति स्फोरयितुम् इदमुक्तं। फलांशे विधिः यदि स्यात् तर्हि तत्रापि निषेधः न प्रवर्तेत, तर्हि फलस्यापि कदाचित् धर्मत्वम् आशङ्क्येत। तथा नास्ति, हिंसां कुर्यादिति तु नैव विधीयते। यो हि हिंसितुमिच्छेत् तस्य अयम् अभ्युपायः इत्येवमर्थः अयमुपदेशः इति। तथा च शेनादेः निषिद्धत्वं नास्ति इति अनेन उक्तम्। तथा च भाष्यकारस्य अयमेव अभिप्रायः लक्ष्यते यत् निषिद्धत्वाभावात् तस्य अधर्मत्वं नास्ति इति। परन्तु सूत्रे यदर्थपदमस्ति तत् साक्षात् निषिद्धपरं नास्ति। यतः तैः किमुच्यते? कः अनर्थः यः प्रत्यवायाय शेनः वज्रः इषुः इत्येवमादिः इति कथयता भाष्यकारेण, एतेषां साक्षात् निषिद्धत्वाभावेपि फलद्वारा प्रत्यवायजनकत्वात् फलद्वारापि यः प्रत्यवायजनकः सः अनर्थत्वात् न धर्मः इति। तथा च श्येनादौ न धर्मत्वं नापि अधर्मत्वम् इति अयं भाष्यकारस्य पक्षः अस्ति। वार्तिककारेण नैर्भर्यं न प्रकटितम् अत्र। तैः किमुच्यते? यदि येनेष्टसिद्धिः स्यात् अनिष्टाननुबन्धिनी तस्य धर्मत्वमुच्येत तदा श्येनादिवर्जनम् इति। यदि येन अनिष्टाननुबन्धिनी इष्टसिद्धिः स्यात् तस्य धर्मत्वमुच्येत। येन अनिष्टं न भवति, इष्टमेव भवति, तादृशस्य धर्मत्वमुच्येत तर्हि शेनस्य वर्जनं नाम धर्मत्वं न भवति इति। तथा च शेनस्य धर्मलक्षणलक्ष्यत्वं नास्ति इति अयं भाष्यकारीयः पक्षः उक्तः। परन्तु तत्र विकल्पः सूचितः यदि इत्यनेन। तदग्रे स्वकीयः पक्षः
अथवा अन्यः कश्चन पक्षः तैस्तु तत्र तटस्थत्वमेव आश्रितं यदि यदा तु चोदनागम्यः कार्याकार्यानपेक्षया धर्म स्यात् तदा श्येनेपि धर्मता इति उक्तं यदा तु चोदनागम्यः कार्याकार्यानपेक्षया धर्मप्रीतिनिमित्तं स्यात् तदा श्येनेपि धर्मता इति कार्याकार्यानपेक्षया इत्युक्ते यत् फलद्वारापि अनर्थं न जनयति तत् कार्यम् इति पदेन गृहीतम् अकार्यम् इत्यनेन यत् फलद्वारा वा अनर्थं जनयति तत् अकार्यम् इति गृहीतं कार्यं वा भवतु अकार्यं वा भवतु यत् चोदनागम्यमस्ति अथ च प्रीतिनिमित्तं भवति प्रीतिनिमित्तं नाम इष्टफलसाधनं भवति तदेव धर्मशब्देन ग्राह्यम् इति यदि उच्येत तर्हि श्येनेपि धर्मता इति इदमपि उक्तम् अधर्मविषये नाम श्येनस्य धर्मत्वम् अस्ति इति एकः पक्षः नास्ति इति एकः पक्षः तस्य अधर्मत्वमस्ति वा न वा इति तत्रापि पक्षद्वयम् उक्तम् यदा तु यदि त्वप्रीतिहेतुरीयः साक्षाद् व्यवहितोऽपि वा तस्याधर्मत्वमुच्येत तदा श्येनेऽप्यधर्मता इति यदि यस्तु अप्रीतिनिमित्तं भवति साक्षाद् व्यवहितोऽपि वा साक्षाद्वा अप्रीतिनिमित्तं व्यवधानेन नाम साक्षात् अप्रीतिनिमित्तत्वं नास्ति फलद्वारा अप्रीतिनिमित्तत्वमस्ति तस्यापि अधर्मत्वम् इति यदि इष्येत तर्हि श्येनेऽपि अधर्मता इति परन्तु यदि इति उक्तत्वात् तस्य अधर्मत्वं नास्ति इत्यपि पक्षः कश्चन अस्ति यश्च भाष्यकारीयः पक्षः इति वार्तिककारैः सूचितम् तर्हि चोदनालक्षणोऽर्थो धर्मः इत्यत्र अर्थपदस्य कथं सार्थक्यं यस्मिन् पक्षे श्येनादेः धर्मत्वमस्ति यतः श्येनादेः वारणार्थम् अर्थशब्दः प्रयुक्तः अर्थशब्देन च यः फलद्वारापि अनर्थो न भवति सः अर्थशब्देन ग्राह्यः इति उक्तम् इदानीं विधिवाक्येन विहितः चोदनालक्षणः यः वर्तते सः धर्मः इति उक्ते सः श्येनसाधारण्येन धर्मत्वम् इष्यते चेत् तर्हि अर्थपदस्य व्यावर्त्यं किमस्ति इति प्रश्नः भवति तदानीं वार्तिककारैः उच्यते क्रियायाः प्रवर्तकं वाक्यमेव चोदना इति न प्रवर्तकं निवर्तकञ्च वाक्यं चोदना चोदनेति क्रियायाः प्रवर्तकं वचनमाहुः इति भाष्यकारेण निदर्शनार्थं प्रवर्तकग्रहणं कृतम् इति तर्हि नकलञ्जं भक्षयेदित्यादिवाक्यमपि चोदना एव ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यादि वाक्यमपि चोदना एव भवति उभयमिह चोदनया लक्ष्यते अर्थः अनर्थश्च कः अनर्थः श्येनः वज्रः इषुः इत्युक्ते तत्सर्वं ब्रह्महत्यादेरपि उपलक्षणार्थम् तर्हि निषिद्धस्य कलञ्जभक्षणादेरपि चोदनालक्षणत्वात् यतः निषेधवाक्यमपि चोदना एव भवति निषिद्धस्य कलञ्जभक्षणादेरपि चोदनालक्षणत्वात् तद्व्यावृत्त्यर्थम् अर्थशब्दः प्रयुक्तः इति अर्थशब्दस्य सार्थक्यमपि तत्र उपपादितम् एवं रूपेण यद्यपि धर्मशब्देन किं ग्राह्यम् इत्यत्र मतभेदः अस्ति परन्तु केन किं भवति इत्यत्र मतभेदो नास्ति यथा अग्निशोमीयपशुहिंसया प्रत्यवायः भवति वा न वा तत्र मतभेदो नास्ति प्रत्यवायो न भवति इत्येव तर्हि तेन किं भवति क्रतूपकारः भवति प्रधानयागस्य उपकारः भवति प्रयाजादिवत् इति तत्र मतभेदो नास्ति एवमेव श्येनादिना किं भवति श्येनादिना अभिचाररूपं फलं जायते तेन अन्यत् किमपि न भवति नाम प्रत्यवायः न भवति श्येनेन तत्फलेन किं भवति अवश्यं प्रत्यवायः भवति तत्रापि भाष्यकारवार्तिककारयोः मतभेदः नास्ति परन्तु खण्डदेवाचार्यैः किमुच्यते भवता श्येनादेः कथञ्चित् धर्मत्वम् उपपादितं केचन यागाः साक्षात् वैरिमरणरूपफलोद्देशेन विहितास्सन्ति वैरिमरणकामो यजेत इति अभिचारार्थं न विहिताः साक्षात् वैरिमरणफलोद्देशेन विहिताः तादृशात्तु कर्मणः यत् फलं जायते
हिंसात्मकमेव तत् यत् इदं कर्मैव हिंसात्मकं यतः प्राणवियोगानुकूलव्यापारः भवति अयं यागः तर्हि अत्र न हिंस्यात् सर्वाभूतानि इति निषेधः प्रवर्तते वा न वा यदि प्रवर्तते इति स्वीकुर्मः तर्हि सिद्धान्तविरोधः यतः अस्माभिः किं स्वीकृतं विहितविषये निषेधः न प्रवर्तते इति वैरिकरणोद्देशेन यागः विहितः अस्ति तस्मात् तत्र तु निषेधः प्रवर्तितुं नार्हति भवतु न प्रवर्तते निषेधः इति चेत् श्येन विलक्षणः अयं यागः भविष्यति ज्योतिष्टोमादितुल्यः श्येन विलक्षणः अयं यागः यत्र च आस्तिकानां निष्कम्पं प्रवृत्ति स्यात् इति अस्मिन् श्येनतुल्यतया निष्कम्पप्रवृत्तिर्न भवति तस्मात् यथा श्येने निष्कम्पप्रवृत्तिः न भवति तथा वैरिमरणोद्देशेन विहिते अपि कर्मणि निष्कम्पप्रवृत्तिस्तु न भवति तस्मादस्य ज्योतिष्टोमादिवैलक्षण्यं तु अवश्यम् उपपादनीयमस्ति इति तदानीं भगवद्गीतावचनं स्वीकृत्य परस्योत्सादनार्थं यत्तत् तामसम् उदाहृतम् इति वचनं स्वीकृत्य तादृशस्य कर्मणः अधर्मत्वम् उपपादितम् परन्तु अधर्मत्वम् उपपादनीयं चेत् तस्य धर्मत्वमपि स्वीकर्तव्यं यतः इदं वचनं धर्मस्य विभागवचनं सात्विकधर्मः तामसधर्मः राजसधर्मः इति धर्माणां विभागवचनम् अस्ति इदं तामसधर्मः कः तत्र परस्योत्सादनार्थं यत् तत् तामसम् उदाहृतम् इति तत्र आत्मनः पीडया यत् तपः क्रियते परस्य उत्सादनार्थं तत् तामसमुदाहृतम् इति अस्ति तर्हि एतादृशस्य कर्मणः तामसत्वकथनेनैव निन्दा प्रतीयते निन्दितत्वात् निषेधः उन्नीयते तथा च निषिद्धत्वात् तादृशस्य कर्मणः अधर्मत्वं भवति इदञ्च अधर्मत्वं श्येनसाधारणं भवति यतः एतादृशकोटौ परस्योत्सादनार्थकर्मकोटौ श्येनोऽपि प्रविशति अतः श्येनस्य वैरिमरणोद्देशेन विहितस्य यागस्य एतादृशस्य अधर्मत्वं भवति परन्तु धर्मस्यैव अवान्तरविभागः तामसधर्मः इति कथितत्वात् तस्य धर्मत्वमपि भवति तथा च किं जातं यत् अलौकिकेन द्वारेण फलं जनयति इष्टं साधय अनिष्टं साधयद्वा इष्टं जनयति अथवा अनिष्टम् असाधयत् इष्टमेव जनयति तादृशं सर्वमपि कर्म धर्मः इति यच्च कर्म प्रत्यवायं जनयति तत् इष्टोत्पत्तिनान्तरीयकतया वा जनयतु अथवा इष्टम् अनुत्पाद्य अनिष्टमात्रं वा जनयतु इष्टमनुत्पाद्य नाम अलौकिकोपायेन प्राप्यमिष्टम् अजनयित्वा यथा कलञ्जभक्षणादिकं भवति लौकिकं तु इष्टं साधयति क्षुन्निवृत्त्यादिरूपम् इष्टं साधयतु परन्तु अलौकिकम् इष्टं किमपि असाधयत् अनिष्टम् उत्पादयति तत्सर्वमपि अधर्मः इति एवं धर्माधर्मत्वं स्वीकृतम् एवं ग्रन्थस्थाः विषयास्सन्ति अत्र कश्चन प्रश्नः भवति भवता विधिविषये निषेधः न प्रवर्तते इति सिद्धान्तः स्वीक्रियते अत्र तु श्येनादौ विधिविषये निषेधः प्रवर्तते इति कथं स्वीक्रियते न तत्र यथा अतिरात्रयागे अतिरात्रे षोडशिनं गृह्णाति इति विधिः अस्ति तत्रैव नातिरात्रे षोडशिनं गृह्णाति इति निषेधोऽपि स्वीक्रियते तद्वदत्र भवतु इति तथा तु अत्र वक्तुं न शक्यते यतः तस्य षोडशिग्रहणस्य क्रत्वर्थत्वमस्ति क्रत्वर्थविषये विधिः निषेधः उभयं प्रवर्तते उभयोः निरवकाशत्वात् तत्र विहितविषये निषेधः न प्रवर्तते इति कथं स्वीकृतं विधेः निरवकाशत्वात् निषेधस्य सावकाशत्वात् तथा स्वीकृतम् अतिरात्रे षोडशिनं गृह्णाति नातिरात्रे षोडशिनं गृह्णाति इति उभौ विधिनिषेधौ निरवकाशौ तस्मात् तयोः विषयभेदो न भवति एकस्मिन्नेव विषये प्रवृत्तिर्भवति अतः तत्र तु बाध्यबाधकभावो न भवति तस्मात् विकल्प एव स्वीकृतः अत्र विकल्पः अपि वक्तुं न शक्यते नाम एतस्य प्रत्यवायजनकत्वं भवति न भवति एवं रूपेण विकल्पस्तु अत्र न भवति अत्र उभयं स्वीक्रियते इति कथमुच्यते इत्युक्ते अत्रापि उभयोः निरवकाशत्वम् इति वक्तव्यम् पुरुषार्थविषयेपि
इमौ विधिनिषेधौ निरवकाशौ इति वक्तव्यम्। यतः परस्योत्सादनार्थं यत् तामसमुदाहृतम् इति वचनं धर्मस्यैव विभाजकमस्ति। तर्हि योऽपि धर्मः अनेन विषयीक्रियते सः केनचित् विधिना विहित एव भवति, अविहितत्वे धर्मत्वमेव न सम्भवति। तस्मात् विधिवाक्यञ्च अवश्यं निरवकाशं भवति, तत्तद्विषये एव प्रवर्तते। विहितमेव उद्दिश्य तस्य अधर्मत्वमपि अनेन बोध्यते इत्यतः निषेधवचनमपि निरवकाशत्वात् प्रवर्तते एव। तस्मात् अत्र धर्मत्वं नाम प्रत्यवायजनकत्वमपि भवति शेनादौ, इदमपि फलजनकत्वमपि भवति इति खण्डदेवाचार्यैः अनेन अभिप्रायेण निगमितम्। तत्र ब्रह्मज्ञानं धर्मः न वा इति एकः विचारः आगतः। यदि ब्रह्मज्ञानस्यापि धर्मत्वमुच्येत तर्हि पूर्वमीमांसाविषयत्वमेव भवति ब्रह्मणः इति कृत्वा पूर्वमीमांसातः उत्तरमीमांसायाः भेदः विषयभेदो न स्यात् इति आक्षेपः आगतः। तत्र च इदमुक्तम्, अयं तु परमो धर्मः यद्योगेन आत्मदर्शनम् इति वचनानुसारेण आत्मज्ञानं धर्म एव, परन्तु तावता विषयभेदः न भवति इति न वक्तव्यम्। ब्रह्मज्ञानं धर्मश्चेदपि ब्रह्म न धर्मः इति कृत्वा तत्र विषयभेदः वक्तुं शक्यते इति एकम् उपपादनमस्ति। एवं रूपेण अत्र धर्मशब्देन मुख्यतया के अर्थाः गृह्यन्ते, तत्र च केषां धर्मलक्षणलक्ष्यत्वमस्ति इत्यत्र मतभेदेन विचारः प्रस्तुतः। तत्र एकः विषयः अवश्यं वक्तव्यः अस्ति, षट्सु अभिचरन् यद्यपि इमे अभिचाराः तामसधर्माः, परन्तु अत्रापि अभ्यनुज्ञाविधिरस्ति। षट्स्वभिचरन् न पतेत् इति गौतमधर्मसूत्रानुसारेण आततायिषु अभिचारः अनुमतः अस्ति। तस्मात् आततायिनः अग्निदो गरदश्चैव इत्यादयः षड् गणिताः परिगणितास्सन्ति। अन्यादेव विचारयन् इति अतः तत् तेषु यदि साक्षात् हननोद्यमः कर्तुं न शक्यते तर्हि आभिचारिकं कर्मापि अनुष्ठातुं शक्यते इति अभ्यनुज्ञाविधिः वर्तते। अभ्यनुज्ञाविधिविषये च अवश्यं निषेधः न प्रवर्तते, तस्मात् तत्र अधर्मत्वं सुतरां नास्ति इति अयं निर्णयः अस्ति। एतावता धर्माधर्मलक्षणलक्ष्यनिर्धारणं यथामति प्रस्तुतम् इति उक्त्वा विरमामि विस्तरात्। धन्यवादाः। इदानीं प्रश्नार्थम् अवसरः। यदि जिज्ञासवः छात्राः अध्यापकाश्च प्रश्नान् प्रष्टुं शक्नुवन्ति। आप्तत्वं पौरुषेयवचनस्य प्रामाण्यार्थमेव अपेक्षितम्। अत्र आप्तत्वस्य अपेक्षा एव नास्ति, नाम आप्तोच्चारितत्वेन प्रामाण्यम् इति नास्ति अत्र। उच्चारितत्वं नास्ति, अप्रामाण्यकारणाभावे प्रामाण्यम्। अप्रामाण्यकारणम् उच्यतां किमपि अस्ति वा? नास्ति। तत्र स एष यज्ञायुधीयजमानः अञ्जसा स्वर्गं लोकं यादि, तत्र तु बाधः आगतः खलु? हा, तत्र बाधस्य परिहारः उच्यते खलु। नित्यः आत्मा साध्यते, आत्मसाधनेन यज्ञायुधित्वम् आत्मनः शरीरे उपचर्यते इति वक्तव्यम्। वाक्यमस्ति चेदपि आप्तत्वं वक्तुं शक्यते वस्तुतः इदानीं पौरुषेयवाक्ये एव आप्तत्वम् अपेक्षते, वक्तुः आप्तत्वम् अपेक्षितं, वक्ता एव नास्ति चेत् कस्य आप्तत्वं वदामः? दोषाभावात् अपौरुषेये वाक्ये इदानीम् अप्रामाण्यसंशयः न भवति। इदं तु इदानीं तु प्रत्यक्षबाधः वर्तते इत्यतः इदानीं तर्हि अंशतः अप्रामाण्यं शङ्कितुं शक्यते वा? चिन्ता भवति, शङ्का भवति, अप्रामाण्यशङ्का, तस्याः वारणं तु इत्थं नित्यस्य आत्मनः साधनेन वारणं भवति।
तदर्थं वक्ता एव नास्ति चेत् वक्तुराप्तत्वं कथं कल्पयामः। अपि च तत्र शेनयागे इदानीं धर्मसाङ्कर्यं न भवति वा? धर्मत्वाधर्मत्वसाङ्कर्यं भवति, तदिष्यते। तदानीं यदि साङ्कर्यं भवति तर्हि लक्ष्यं किं धर्मलक्षणस्य? तत् साधारणं व्यावर्त्यं किम् इति वा? तदेव, इदानीं लक्षणेन किं क्रियते तर्हि? लक्षणस्य व्यावर्त्यं तद्भवति, ब्रह्महत्यादिकं भवति, कलञ्जभक्षणं ब्रह्महत्यादिकं व्यावर्त्यं भवति, सेनादिः न व्यावर्त्यः। वार्तिककारमते इति भाति, कलञ्जभक्षणम् अधर्मः, शेनस्तु धर्मः धर्मः भवितुम् अर्हति। तर्हि कलञ्जभक्षणादि व्यावर्त्यर्थम् अर्थपदम् इति खलु उक्तम्। किन्तु कलञ्जभक्षणशेनयोर्मध्ये कलञ्जभक्षणम् अधर्मः, शेनः धर्मः इति स्वीकारापेक्षया शेनः अधर्मः कलञ्जभक्षणं कथञ्चित् धर्ममपि भवितुम् अर्हति इति भाति। कारणं कलञ्जभक्षणं भवति चेत् कस्यचिदेकस्य अनिष्टं भवति, शेनश्चेत् अन्यस्यापि अनिष्टं भवति। तद्विषये वार्तिककारैः बहु उक्तम्। यदि अस्माभिः लौकिकोपायैः कस्य केन कया क्रियया कस्य अनिष्टं भवति, कया क्रियया कस्य उपकारः भवति इति दृष्ट्वा उपकारकक्रिया धर्मः, हानिकारकक्रिया अधर्मः, एवं रूपेण वयं लोकतः निश्चिनुमश्चेत् सुरापानेन कः धर्मः अधर्मः, परस्त्रीगमनेन कः अधर्मः? सर्वं कलञ्जभक्षणसममेव अस्ति, कलञ्जभक्षणसममस्ति न, तत्र न वक्तव्यं वदामि न, परस्त्रीगमनेन उभयोः भूयान् उपकारः भवति, सुरापानेन सुरापानेन उपकारः भवति। कलञ्जभक्षणसुरापानयोः महदन्तरं तु नास्ति, नाम अनिष्टजनन आत्मनः अनिष्टं भवति, आत्मनः अनिष्टम् इत्यपेक्षया इष्टमपि भवति खलु? इष्टमपि भवति। तर्हि भवद्भिः विधिनिषेधौ अतिक्रम्य धर्मत्वाधर्मत्वनिर्णयः कर्तुमेव न शक्यते, केवलम् उपकारादिकं स्वीकृत्य। अतः धर्मलक्षणं पृथक् न, तत्र धर्मत्वाधर्मत्वनिर्णयः विधिनिषेधमन्तरा नैव कर्तव्यः। यदि उपकारादिमात्रेणैव धर्मत्वम् इति उच्यते तर्हि लोके धर्मव्यवस्था एव भज्यते इति। चोदनालक्षणः एव धर्मः। तत्र ब्रह्मज्ञानस्यापि धर्मत्वं भवतु इति खलु उक्तम्। एवं ज्ञानविधिः अङ्गीक्रियते वा? ज्ञानविधेयत्वम् उच्यते खलु, ज्ञानविधिर्नास्ति इति, विधिर्नास्ति इति, परन्तु अयन्तु परमो धर्मः यद्योगेन आत्मदर्शनम् इति उच्यते खलु। तर्हि आत्मदर्शनं धर्मः इत्युक्ते दर्शनं फलत्वेन कुत्रचित् तत्र आत्मावारे द्रष्टव्यः इत्यादि स्थलेषु फलं भवति इत्युच्यते, तत् साधनत्वेन श्रवणादिकं विधीयते। तर्हि आत्मदर्शनं नाम आत्मज्ञानानुकूलव्यापारः इति उक्त्वा तादृशश्रवणादिः विधीयते इति स्वीकृत्य तत्र धर्मत्वं, तत्र धर्मत्वम् उच्यते चेत् क्लेशः एव नास्ति, तत्र विषयभेदः स्पष्टः अस्ति, तस्य तु धर्मत्वम् इष्टम्। परन्तु अत्र दर्शनशब्दस्य लक्षणानापेक्षिता साक्षात् ब्रह्मज्ञानमेव धर्मः अस्तु इति ग्रन्थे उक्तमिव स्मर्यते। दर्शनं तु विधातुं न शक्यते, साधनम् अतः एव उक्तं लक्षणया, दर्शनसाधनं विधीयते इति, दर्शनस्य साक्षात् अविधेयत्वात्। तर्हि दर्शनानुकूलव्यापारः विधीयताम् तथा सति लक्षणा भविष्यति खलु, अत्र लक्षणा कर्तव्या भवति, तथा ग्रन्थे लक्षणा नोक्ता, लक्षणमेव परिवर्तितं किञ्चित्, धर्मलक्षणमेव किञ्चित् परिवर्तितम्। यतः चोदनालक्षणत्वं तत्र यथा स्वर्गादेः धर्मत्वं वेदबोधितेष्टसाधनताकत्वम् इति उक्तं खलु, कथञ्चित् विधिवाक्ये यथा आत्मसमवेतस्य धर्मत्वम् उक्तम्, आत्मसमवेतस्य अपूर्वस्य धर्मत्वम् उक्तं, तादृशं धर्मत्वम् अत्र नोक्तम्। अत्र तु विधिविषयत्वादेव धर्मत्वं, कृतिव्याप्यत्वं कृतिव्याप्यत्वमपि नास्ति, कृतिव्याप्यत्वं नास्ति, किञ्चित् लक्षणं तादृशं कृतं येन आत्मदर्शनस्य सङ्ग्रहः भवतु इति। कदाचित् विहितत्वं
अनिवेश्य कदाचित् प्रतिषिद्धत्वं तु नास्ति। अतः धर्मः एतद्वचनस्य मुख्यार्थलाभार्थं किञ्चित् तादृशं लक्षणं परिष्कृतं येन अविहितस्य अविहित विधिविषयत्वाभावेऽपि सङ्ग्रहः स्यात् इति। ज्ञानमपि क्रिया इति स्वीकृत्य तत्र उपासनादिषु तथा उच्यते, तादृशं स्वीकृत्य वक्तुं शक्यते। उपासनं तु विधीयते इत्येव। एवं धन्यवादाः। इदानीं छात्राः अस्तु। तत्र अन्ते आततायिवधस्य विषये तस्य धर्मत्वमस्ति इत्युक्तं, एवं किन्तु तत्र छन्दोगवाक्यं किञ्चित् अहिंस्यन् सर्व अहिंसन् सर्वभूतानि अन्यत्र तीर्थेभ्यः इत्युक्तं, तत्र तीर्थे तीर्थपदेन अगर्हिताय अहिंसा तस्य पर्युदासः कृतः, तत्र च अप्पय्यदीक्षितैः एवमुच्यते श्येनेनाभिचरण्यदेत, एवमेव आततायिविषये आततायिवधविषये तयोः प्रायश्चित्तविधानात् विहितयोरपि गर्हितत्वम् अस्ति एवञ्च निषेधविषयत्वम् आयाति इति। तत्र आततायिविषये वा अन्यविषये वा द्वयोः श्येनेन तैः इदं वाक्यद्वयमिदम् उदाहृतं, तत्र श्येनेनाभिचरण्यजेत एवञ्च आततायिनमायान्तं हन्यादेवा विचारयन् इति विहितयोरपि अभिचार आततायिवधयोः गर्हितत्वम् अस्ति इति प्रायश्चितविधानात्। परं कदाचित् एवं स्यात् हन्यादेवाविचारयन् इति अभ्यनुज्ञाविधिविषये कुत्रापि प्रायश्चित्तं न भवति, निषेधः न प्रवर्तते। तेषाम् अभिप्रायः विहिताहिंसा एवञ्च अविहितप्रायश्चित्तं यत् कर्म तयोः द्वयोः सङ्ग्रहः कर्तव्यः यत्र निषेधस्य प्रवृत्तिर्न भवति। यत्र प्रायश्चित्तं विहितमिति दर्शनीयमस्ति तदर्थम् इदं वाक्यं तैः उद्धृतम्। तत्र आततायिवधे प्रायश्चित्तम् इति कथं स्यात्? यदि आततायिवधारहणः इति वाक्यमस्ति, अन्यादेवाविचारयन् इति वाक्यमस्ति, कथम् आततायिवधे प्रायश्चित्तम् इति वक्तुं शक्यते? अभ्यनुज्ञाविधिविषये न श्येनस्यापि षट्स्वभिचरन् न पतेत् इति सूत्रमस्ति खलु, तया स्मृत्या श्येनस्यापि आततायिवधार्थं प्रयोगश्चेत् न पातित्यहेतुत्वं, तर्हि प्रायश्चित्तविधानमपि प्रयोजकं न भवति। कस्यचित् कर्मणः दोषहेतुत्वमस्ति इति तत्र प्रायश्चित्तं विहितं, तत्र यदि अभिचारे प्रायश्चित्तं कर्तव्यम् इति सामान्यतः विहितं, षट्स्वभिचरन् न पतेत् इति विशेषतः अभ्यनुज्ञातमस्ति, तदानीम् अभ्यनुज्ञाविधिविषयांशं परित्यज्य अन्यत्र प्रायश्चित्तं भवति। तर्हि एकस्य तु समाधानं वक्तुं शक्यते, एकस्य अंशस्य आभिचारिके कर्मणि कृते प्रायश्चित्तं कर्तव्यम् इति उक्तत्वात् तत्कर्म अनाततायिविषये यदि अनुष्ठितं तर्हि प्रायश्चित्तं कर्तव्यम् इति तद्विषयतया नेतुं शक्यते। परन्तु आततायिवधः इति यत् सामान्यतः उक्तं तत्रापि प्रायश्चित्तं कथम् इति तु आततायिवधोद्देशेनैव शेनयागः यदि विहितः न द्वयं पृथक्तया उद्धृतम् इति वदति, तत्र इदं प्रायश्चित्तं एकं तु आततायिनः साक्षाद्वधः आयुधैः आततायुद्देशेन शेनाद्यनुष्ठानं, तत्र उभयत्रापि प्रायश्चित्तापेक्षा नास्ति खलु इति इदानीं मम चिन्तनम्। तर्हि विधिविषये सामान्यतः नास्ति इत्युक्तं, ततः परम् अभ्यनुज्ञाविधिविषये तु सुतरां नैव भवति इत्युच्यमानमस्ति, निषेधप्रवृत्तिः एवं निषेधप्रवृत्तिः अभ्यनुज्ञाविधिविषये न भवति। तत्र कः विशेषः इत्युक्ते साधनस्य अनिष्टत्वं कथमपि आपादयितुं न शक्यते इति वा? एवम् अभ्यनुज्ञाविधिविषये निषेधः न प्रवर्तते, अभ्यनुज्ञाविधिविषये निषेधः न प्रवर्तते इत्युक्ते इष्टसाधनत्वमपि नास्ति, वस्तुतः अभ्यनुज्ञाविधिस्थले किं बोध्यते? इष्टसाधनत्वं न बोध्यते, इष्टसाधनत्वं प्रमाणान्तरादवगतं, किं बोध्यते? अनिष्टसाधनत्वं यदवगतं निषेधवाक्येन तदभावः बोध्यते, तर्हि अनिष्टसाधनत्वं नास्ति चेत् किमर्थं प्रायश्चित्तं? साधारणलौकिकक्रियावत् तदपि कर्म, तदपि कर्म, तथापि तस्य धर्मत्वम् इति किमर्थम् उच्यते इत्युक्ते अलौकिकोपायेन साधयति खलु इष्टं, तस्मात् चोदनालक्षणत्वात् तस्य धर्मत्वमपि आततायिवधः तादृशः भवति वा? आततायिवधः लौकिकक्रियावत् भवति।
परंतु तस्य ग्रंथस्य सामंजस्यं चिंतनीयमस्ति। तत् प्रायश्चित्तम् इति अन्ये व्यवहरन्ति, मीमांसकाः प्रायश्चित्तम् इति न व्यवहरन्ति, संज्ञपन होमः इत्येव वदन्ति, न तु प्रायश्चित्तम् इति। संज्ञपनम् एतत् दोषनिवृत्त्यर्थम् इत्येव, संज्ञपनं दोषाय, संज्ञपन होमः प्रायश्चित्तरूपेण इति अन्ये वदन्ति, प्रायश्चित्तहोमः इति मीमांसकाः न वदन्ति। तत्र व्यत्यासेनापि तत्र अर्थवादवत् तत् मन्त्रार्थोपि प्रशंसाद्यर्थे नेयः इति उच्यते तादृशस्थले। अनुष्ठीयते, वैदिकैरपि अनुष्ठीयते, ये निषेधः न प्रवर्तते तद्विषये इति वदन्ति तेपि अनुतिष्ठन्ति, एवम् अनुतिष्ठन्ति, न अनोच्यते। भीत्या इति न, विहितत्वात् अनुतिष्ठन्ति तावदेव। परन्तु अनुष्ठानस्य हेतुस्तु अयमेव अस्तु, धन्यवादः। इदानीम् अग्रे कालज्ञाः अत्र ताध्यक्षपदे उपविष्टास्सन्ति, विराजन्ते, अतः ज्योतिषे कश्चन विचारः भवतु इत्यतः क्रमे किञ्चित् वैलक्षण्यं सम्पाद्यते अग्रे, यतः अन्ते च ज्योतिषे पुनः स्यात् भवति, अतः मध्ये क्रमे वैलक्षण्यं सम्पाद्य परिहाराय अतः इदानीं बृजेश पाठकवर्याः सम्प्रार्थ्यन्ते नवविधकालमानानि इति विषये स्वकीयं वाक्यार्थम् उपस्थापयन्तु इति। तस्मै नमः परमवेगवते क्षराय व्यालोत्कटाय गगनध्वजप्राणधाम्ने सृष्टिस्थितिप्रलयहेतुधराय तुभ्यं घोराय कालपुरुषाय महेश्वराय, घोराय कालपुरुषाय महेश्वराय। अत्र मञ्चे विराजमानाः अस्माकं निदेशकवर्याः, वाक्यार्थपरिषदः अस्माकं संयोजक आचार्याः, पुनश्च ताताचार्यवर्याः, उमा काटूरी भगिनी, अन्य च अत्र सभायाम् उपस्थिताः ज्येष्ठाः वरिष्ठाः आचार्याः, सर्वेषाम् अभिनन्दनं यथायोग्यम् अभिनन्दनं कृत्वा कालमानानि, नवविधकालमानानि विषये किञ्चित् वक्तुम् उत्सहे। तत्र नवविधकालमानानि, नवविधकालमानानि एव किमर्थं, नव एव किमर्थं, पञ्चविधं किमर्थं न, षड्विधं किमर्थं न, एवं विचारे सति अङ्कस्य यदा गणना क्रियते तदा एकं तः नवपर्यन्तं तत्र नवपूर्णाङ्कः भवति, तेन नवविधकालमानम् इति उच्यते, तदा तस्य पूर्णता भवति। तत्रापि कलसङ्ख्याने धातुः अस्ति, तेन कालः शब्दः निष्पद्यते कलसङ्ख्याने धातुना। तस्य एकं श्लोकः, एकः श्लोकः अपि अस्ति, कालः कलयते विश्वं तस्मात् कालो विधीयते, एवमपि अस्ति कालः पचति भूतानि, तथा च कालस्य वैशिष्ट्यमस्ति। कालोपि द्विविधः उच्यते, लोकानां मन्त्रकृतकालः कालोऽन्यः कलनात्मकः। नवविधकालमानं यदस्ति तद् कलनात्मककालेषु परिगण्यते, तत् कलनात्मकः कालः अस्ति। अन्तकृतकालः यदस्ति तदस्माकं सामर्थ्यात् बहिः अस्ति, अतः तस्य गणना अस्माभिः न क्रियते। पुनः अस्माकं ये पूर्वाचार्याः सन्ति तेषु अपि एवं मतं, तेषामपि एवं मतं न आसीत् यत् तस्य कालस्य गणनायाः कुत्रापि आवश्यकता अथवा अपेक्षा अस्ति इति। तत्र किमर्थं कालस्य चिन्तनं, सर्वप्रथमं किमर्थं कालस्य चिन्तनम्, एवम् अस्माकं जिज्ञासा आगच्छति। तदा वेदाः यज्ञार्थमभिप्रवृत्ता कालानुपूर्व्या विहितास्य यज्ञाः तस्मादिदं कालविधानशास्त्रं यो ज्योतिषं वेत्ति स वेदयज्ञान्। पुनश्च श्रौतस्मार्तकर्माण्यपि तदर्थमपि उक्तं विनयितदखिलं कर्म श्रौतस्मार्तं न सिद्ध्यति, एतद्विना स्मार्तकर्मम् अथवा श्रौतकर्मं न सिद्ध्यति, अतः कालस्य महत्त्वमस्ति। तदा एवं जिज्ञासा भवति कति कालस्य भेदः
कति सन्ति इति जिज्ञासा अस्माभिः भवति. कालस्य यदा महत्त्वम् अस्माभिः ज्ञायते तदनन्तरं तस्य विषये जिज्ञासा भवति, तदा उत्तरं दीयते. नवविधकालमानानि भवन्ति. सूर्यसिद्धान्ते तस्य विषये उक्तं. मानाध्यायः एकं स्वतन्त्रतया तत्र सूर्यसिद्धान्ते उक्तं वर्तते. मानाध्यायः तस्मिन् नवविधकालमानविषये उक्तं वर्तते. नवविधकालमानानि कानि सन्ति? तदा तत्र श्लोकः अस्माभिः प्राप्यते. ब्राह्मं दिव्यं तथा पितृं प्राजापत्यञ्च गौरवं सौरञ्च सावनं चान्द्रम् आर्क्षेमानानि वैनव. एवं सर्वप्रथमम् अस्ति ब्राह्ममानं. ब्रह्मणः यद् मानमस्ति तदेव ब्राह्ममानम् इति उच्यते. तद् भवति कल्पात्मकः. एकः कल्पः ब्रह्मणः दिनं भवति तथा च सर्वरीतस्य तावति. एकः कल्पः तस्य तेषां ब्रह्मणः रात्रिः भवति. कल्पद्वयं ब्रह्मणः अहोरात्रं भवति. कल्पद्वयात्मकम् एकस्य कल्पस्य मानं भवति 4 अरब 32 करोड़ एवं मानं तस्य भवति. एकस्य दिनस्य एकस्य कल्पस्य तद् मानमस्ति. यदि अहोरात्रमानम् अस्माभिः गण्यते चेत् तदेव द्विगुणी करणीयं भवति. द्विगुणितं क्रियते चेत् किं भवति? 8 अरब 64 करोड़ एवं प्राप्यते तेषां ब्रह्मणः वर्षं, तेषाम् अहोरात्रं. यथा अस्माकं अहोरात्रं यद्भवति एकस्मिन् मासे 30 अहोरात्राणि भवन्ति, तथैव तेषामपि 30 अहोरात्राणि सन्ति. स्कन्दपुराणे प्रभासखण्डे 30 कल्पानां नामानि अस्माभिः प्राप्यते. एवं जिज्ञासा भवति यत् तेषाम् एकस्मिन् मासे तु 60 कल्पाः सन्ति, तर्हि 30 कल्पानां नामानि एव कथं? तदा एवम् उच्यते, यथा अद्य सोमवासरः अस्ति तर्हि दिनस्य नामपि सोमवासरः अस्ति, रात्रेः नामपि सोमवासरः एव. रात्रौ अद्य या रात्रिः अस्ति तस्य किमपि भिन्ननाम तु नास्ति. तथैव एकस्य कल्पस्य यद् नाम अस्ति तदेव ब्रह्मणः दिनस्यापि भवति रात्रौ अपि भवति. नाम कल्पद्वयात्मकस्य कृते एकनाम तत्र उक्तं वर्तते. एवं 30 कल्पानां नामानि अष्कन्दपुराणे प्रभासखण्डे प्राप्यते. तदा एवं जिज्ञासा भवति यत् एतस्य प्रयोगः कुत्र भवति? एतावान् बृहत्कालः अस्ति ब्रह्मणः कालः, एकस्मिन् अहोरात्रे 8 अरब 64 करोड़ वर्षाणि भवन्ति, तस्य प्रयोगः कुत्र भवति? कुत्रापि अस्माभिः प्रयोगः तस्य क्रियते न वा? एवं तर्हि तस्य कृते सरलतया यद् उदाहरणमस्ति तद् वदामि. अस्माभिः प्रतिदिनं सन्ध्यायां सन्ध्याकर्मणि अथवा पूजनकर्मणि सङ्कल्पः क्रियते. तदा तस्मिन् सङ्कल्पे किमुच्यते? ओं विष्णुर्विष्णुर्विष्णुः, ओं नमः परमात्मने पुराणपुरुषोत्तमस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणोऽह्नि द्वितीयपरार्धे. अह्नि नाम दिनं, ब्रह्मणः दिनं, ब्रह्मणोऽह्नि द्वितीयपरार्धे. ब्रह्मणः द्वितीयः परार्धः इदानीं चलति इति प्रथमः कालः तत्र उच्यते, ब्रह्मणोऽह्नि द्वितीयपरार्धे. एवं तत्र ब्रह्मणः यत् कालः अस्ति कल्पः, तस्य प्रयोगः कृतः. एवं ब्राह्ममानः मानं मया अत्र उपस्थापितम्. अनन्तरं द्वितीयं भवति दिव्यमानं. दिव्यं मानं तत्तु देवतानाम् अथवा देवलोके तस्य प्रयोगः क्रियते. अस्माकं षड्मासपर्यन्तं यथा अस्माकं भवति आवर्षम् एकवर्षं यथा अस्ति, तद् तेषां देवतानाम् एकं दिनं भवति. षड्मासात्मकं दिनं, षड्मासात्मिका रात्रिः. एवं मेषराशितः कन्याराशिपर्यन्तं यदा सूर्यः सञ्चारः करोति तदा वयं वदामः किम्? उत्तरगोलः अस्ति इति. यदा उत्तरगोले सूर्यः भवति तदा देवतानां दिनं भवति. यदा दक्षिणगोले सूर्यः भवति, नाम तुलाराशितः मीनराशिं यावत् यदा सूर्यः भवति तदा देवतानां रात्रिः भवति. एवम् आवर्षम् अस्माकम् एकं वर्षं यथा भवति स एव वर्षः देवतानां कृते एकम् अहोरात्रम् एव अस्ति, अहोरात्रम् इव भवति. तस्य प्रयोगः अपि बहुत्र क्रियते. यथा चिन्तयन्तु, अस्माभिः चैत्रमासे प्रतिपदायां चैत्रशुक्लप्रतिपदायां किं क्रियते? वर्षारम्भः क्रियते. देवतानां दिनारम्भः जातः सूर्यस्य मेषसङ्क्रान्तौ, तस्मिन् मासे मेषसङ्क्रान्तिः भवति चैत्रमासे. अथवा एवम् आङ्ग्लदिशा पश्यामश्चेत् अप्रैल् मासे तदा देवतानां दिनारम्भः भवति, अस्माकमपि वर्षारम्भः तदेव क्रियते चैत्रशुक्लप्रतिपदि. एवं तस्यापि प्रयोगः बहुत्र अस्ति, बहुत्र तस्य उपयोगः दिव्यमानस्य उपयोगः अस्माभिः क्रियते. सङ्कल्पे अपि उच्यते,
उत्तरगोले सूर्यः याम्यगोले वा सौम्यगोले एवम् उच्यते एवम् उत्तरायणं दक्षिणायनमपि सङ्कल्पे उच्यते एवं द्वितीयं मानं भवति दिव्यमानं तृतीयं मानं भवति पितृमानं ब्राह्मणं दिव्यं तथा पितृं तृतीयं मानं भवति पितृमानं यथा इदानीं तु तत् पितृपक्षः चलत्यपि पितृपक्षः इदानीमस्ति पितॄणां कृते यस्य मानस्य उपयोगः क्रियते स एव भवति पितृमानम् अस्माकं तत्र मासे पश्यामः चेत् कृष्णपक्षः शुक्लपक्षः एवं भवति स एव अस्माकं कृते तु एकमासमस्ति परं पितृलोके स एव मासः अहोरात्रात्मकः भवति अस्माकम् एकः मासः पितॄणाम् एकम् अहोरात्रं भवति पञ्च अस्माकं पञ्च पञ्चदशतिथयः ये भवन्ति कृष्णपक्षे पुनश्च पञ्चदशतिथयः ये भवन्ति शुक्लपक्षे तम् आहत्य पितृलोके एकं मासं भवति पूर्णिमातिथिः देवतानां मध्याह्नकालः उच्यते तथा च अमावस्यातिथिः देवतानां मध्यरात्रिः उच्यते अष्टमी एवं तेषां सन्धिकालः भवति अष्टम्यां तेषां सन्धिः भवति एवं पितृमानानां प्रयोगः अपि अस्माभिः क्रियते एतद्विषयेपि तत्र सुरसिद्धान्तेपि उक्तमस्ति श्राद्धविषयेपि एतस्य विचारः क्रियते श्राद्धविषये यदा अस्माभिः किमपि निर्णयं क्रियते चेत् एतद्विषयं विचार्यते अनन्तरं भवति प्राजापत्यमानं तस्य उपयोगः मन्वन्तरः अस्माभिः श्रुतं स्यात् स एव मन्वन्तरः किमस्ति प्राजापत्यमानम् उच्यते यथा इदानीं नवरात्रम् आगच्छति तदा अस्माभिः दुर्गासप्तशत्याः पाठं क्रियते तस्मिन् प्रथमे अध्याये प्रथमे एव श्लोके किमुच्यते श्रावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम इदानीं मन्वन्तरः चलति कः मन्वन्तरः सङ्कल्पे एव उच्यते किं ब्रह्मणो हि द्वितीयपरार्धे वैवस्वत् मन्वन्तरे इति इदानीं वैवस्वत् मन्वन्तरः चलति सप्तमः मन्वन्तरः भवति वैवस्वत् मन्वन्तरः अग्रिमः मन्वन्तरः भवति सावर्णी मन्वन्तरः तस्य कथा अस्मिन्नेव मन्वन्तरे वैवस्वत् मन्वन्तरे एव सावर्णी मन्वन्तरे मन्वन्तरस्य कथा अस्माभिः पठ्यते दुर्गासप्तशत्यां प्रतिवर्षं नवरात्रौ नवरात्रौ अस्माभिः तत्र पठ्यते सावर्णिः सूर्यतनयो यः राजा तत्र राजा सूरथः अस्ति तस्य कथा तत्र प्रदत्तः अस्ति राजा सूरथः एव देव्याः वरं लब्ध्वा अग्रिमस्य मन्वन्तरस्य राजा भविष्यति एवं तत्र उक्तमस्ति त्रयोदशे अध्याये अपि एवम् उक्तमस्ति दुर्गासप्तशत्यां तद् तर्हि मन्वन्तरमानं यदस्ति तदेव प्राजापत्यमानम् इति उच्यते तस्य मानं कियद्भवति तत्र पश्यामः युगानां सप्ततिः सैका मन्वन्तरमिहोच्यते सप्ततिः सैका 70+1 71 नाम एकसप्ततिः एकसप्ततिः युगानाम् एकं मन्वन्तरं भवति युगानां नाम सत्युगद्वापरयुक्तत्रेतायुग् एवं नास्ति तत्र महायुगमस्ति महायुगं नाम सत्युगद्वापरयुक्तत्रेतायुग् कलियुग् एवम् आहत्य चतुर्णां युगानां यजमानं भवति तदेव युगमानम् अत्र कथितं वर्तते चतुर्णां युगानाम् आहत्य यद्मानमस्ति तदेव युगमानम् अत्र उक्तमस्ति तेषाम् एकसप्ततिः युगानां यद्मानमस्ति तदेव मन्वन्तरमानं भवति तस्य सङ्ख्या कुत्रचित् चतुर्दश मन्वन्तराणि भवन्ति एवं कुत्रचित् तस्य मन्वन्तरस्य सङ्ख्या चतुर्दश इति उक्तं वर्तते एतदेव प्राजापत्यमानम् उच्यते तस्यपि प्रयोगः अस्माभिः सङ्कल्पे क्रियते तत्र यदि एकसप्ततिः मानमस्ति तर्हि इदानीं कलियुगः चलति स च कलियुगः प्रथमस्य महायुगस्य अस्ति वा द्वितीयस्य अस्ति वा तृतीयस्य अस्ति वा तस्य ज्ञानं कथं सङ्कल्पे एव उच्यते अष्टाविंशतितमे युगे अष्टाविंशतितमः अस्य वैवस्वत् मन्वन्तरस्य अष्टाविंशतितमः युगः इदानीं चलति तस्य अष्टाविंशतितमस्य युगस्य कलियुगः इदानीं प्रवर्तमानः वर्तते एवं प्राजापत्यमानं तत् जातम् अनन्तरं भवति गौरवमानं तस्य तु बहुधा उपयोगः अस्ति यथा दक्षिणभारते इदानीं क्रोधी संवत्सरः चलति उत्तरभारते कालियुग् संवत्सरः चलति संवत्सरमानं यदस्ति तद् गौरवमानेनैव प्रवर्तते पुनश्च कुम्भपर्व अस्माभिः श्रुतं स्यात् स च कुम्भपर्वः द्वादशवर्षेषु आगच्छति एवं षष्टिवत्सरेषु महाकुम्भः भवति षट्सु वर्षेषु पुनः अर्धकुम्भः भवति तदपि कुम्भपर्वः गौरवमानेनैव प्रवर्तते गौरवमानेनैव तस्य निर्धारणं क्रियते एवं संवत्सरस्य निर्धारणं कुम्भपर्वस्य निर्धारणं
अन्य भी बहव विषय सन्ति संहिताशास्त्रु यथा अस्माभिः वैश्विकफलकथनं क्रियते तदा अपि गुरोः चरणं अस्माभिः विचार्यते। यदा गुरुः अतिचारी भवति तदा विश्वे बहुत्र स्थलेषु युद्धादिकं दृश्यते। तस्य विषये ज्योतिषरहस्य इति ग्रन्थे जगजीवन दासगुप्त महोदयेन बहुषु उदाहरणेषु तस्य तद्विषयम् उपस्थापितं वर्तते, तत्र द्रष्टुं शक्यते। अतः संवत्सरस्य संवत्सरमानस्य नाम गौरवमानस्य प्रयोगः अपि बहुत्र अस्माभिः क्रियते एव। सङ्कल्पे अपि उच्यते ग्रहाणां राशिस्थितिः कुत्र कुत्र के ग्रहाः विराजमानाः सन्ति तदस्माभिः उच्यते। एवम् अग्रिमः वर्तते सौरमानम्। सौरमानस्य प्रयोगः तु अस्माभिः सर्वदैव क्रियते। सङ्क्रान्ति अस्माभिः उच्यते, तदेव सौरमानं भवति। सूर्यस्य एकराशौ सङ्क्रान्तिः, अनन्तरं द्वितीय एकसङ्क्रान्तितः द्वितीयसङ्क्रान्तिं यावत् यत् कालं भवति तदेव कालः सौरमानम् इति उच्यते। यथा मकरसङ्क्रान्तिः अस्माभिः सर्वे कुर्वन्ति प्रायशः। ये किमपि न जानन्ति धर्म सङ्क्रान्तिविषये, बहुधा न जानन्ति, तेपि मकरसङ्क्रान्तिः तु मन्यन्ते एव, कुर्वन्ति एव। तत्र तीर्थाटनं कुर्वन्ति, नदी तटे गत्वा स्नानादिकं दानादिकं जपादिकं कुर्वन्ति। तद् यद् मानमस्ति मकरसङ्क्रान्तिः, केन मानेन तद् निर्णीतं, तद् सौरमानेन निर्णीतम्, एवं वक्तुं शक्यते। एवम् अस्माभिः अधिमासः क्षयमासः एवं तस्य प्रयोगः क्रियते। तस्य मानस्य आनयनं सूर्यचन्द्रयोः मानेन क्रियते। तत्रापि सौरगणना एव प्रधानतया विद्यते। एवं सौरमानेन अस्माभिः खरमास इति श्रुतं स्यात्, खरमासः भवति। एकस्मिन् वर्षे यदा सूर्यः धनुराशौ भवति तदा धन्वर्कदोषः अथवा खरमासः इति उच्यते। यदा सूर्यः मीनराशौ भवति तदा मीनार्कदोषः अथवा खरमासः इति उच्यते। स च खरमासः अपि सौरमानेनैव गण्यते। अग्रिमः भवति श्रावणं मानम्। उदयादुदयं भानोः भूमेः श्रावणवासरः। यदा सूर्यः उदेति, अनन्तरं पुनः सूर्योदयः भवति, अनयोः द्वयोः सूर्योदयकालयोः मध्ये यत् कालः यः कालः तिष्ठति स एव कालः किमुच्यते, श्रावणम् एवम् उच्यते। यथा अस्माभिः कथ्यते एकस्मिन् वर्षे वयं वदामः एकस्मिन् वर्षे पञ्चषष्ट्यधिकत्रिशत दिनानि भवन्ति। तानि दिनानि सौरमानेन सन्ति वा, चान्द्रमानेन सन्ति वा, श्रावणमानेन सन्ति वा, ब्रह्ममानेन सन्ति वा, तदा तस्य उत्तरं भवति श्रावणमानेन। तत् श्रावणं मानमस्ति। सौरमानेन वदामश्चेत् एकस्मिन् वर्षे षष्ट्यधिकत्रिशत दिनानि एव भवन्ति। श्रावणमानेनैव एकस्मिन् वर्षे पञ्चषष्ट्यधिकत्रिशत दिनानि सन्ति। यदा एवं वदामः तदा अस्माकं भावः अस्ति यत् एकस्मिन् वर्षे पञ्चषष्ट्यधिकत्रिशत वारं सूर्योदयः भवति, तदा तदेव तस्य अभिप्रायः, तस्य अभिप्रायः एवं क्रियते, एवं भवति। श्रावणमानस्य प्रयोगः श्रावणमानेनैव अस्माकं सप्ताहः अस्ति। सप्ताहस्य प्रयोगः अस्माभिः क्रियते, सोमवासरः, मङ्गलवासरः एवं बुधवासरः, तद् श्रावणमानेन भवति। अनन्तरं भवति चान्द्रमानं। चान्द्रमानेन अस्माभिः चैत्रवैशाखज्येष्ठमासाः एवं चान्द्रमासाः श्रुताः एव, अनन्तरं तिथयः भवन्त्येव। अस्माकं ये पर्व तस्य विषये नक्षत्रमानस्य भेदप्रभेदाः बहवः सन्ति। सूर्यसिद्धान्ते अपि उक्तं यदा सूर्यः चन्द्रः यदा पूर्णिमायां चित्रानक्षत्रे आगच्छति तदा चैत्रमासः भवति, यदा चन्द्रः पूर्णिमायां विशाखानक्षत्रे आगच्छति तदा वैशाखमासः भवति, एवं। पुनश्च अस्माकं हस्ते घटयः सन्ति, एतद् केन मानेन एतस्य गणना भवति, सौरमानेन वा, चान्द्रमानेन वा, सावनमानेन वा, अथवा ब्रह्ममानेन वा, एतस्य निर्धारणं नक्षत्रमानेन भवति। यदा सूर्यः भवति तदा एतस्य आरम्भः न भवति, एतत् सुनिश्चितमस्ति, क्रमेणैव चलति। सूर्यसिद्धान्ते मध्यमाधिकारे अपि उक्तं नाडिषष्ट्यात् नाक्षत्रम् अहोरात्रं प्रकीर्तितं। नाडिषष्ट्यात् नाक्षत्रम् अहोरात्रं प्रकीर्तितम्। एकस्मिन् अहोरात्रे षष्टिनाड्यः भवन्ति, षष्टिनाडिषु चतुर्विंशतिहोराः भवन्ति। अतः एतस्य निर्धारणमपि पुनः येषु स्थलेषु सूर्योदयः सूर्यास्तश्च स समयेन भवति, बहुदिनं यावद्दिनमेव भवति, तदा रात्रौ यथा नार्वे इत्यादि देशेषु भवति, कथं तत्र रात्रौ किं कुर्वन्ति, तत्र सर्वं पट्टा अथवा वस्त्रेण सर्वम् आच्छादितं कृत्वा तत्र कृत्रिम नैट् एवं जनरेट् कृत्वा शयनं कुर्वन्ति नार्वे इत्यादिषु देशेषु।
अंधकारं संपाद्य शयनं कुर्वन्ति तेषु स्थलेषु कथं समयगणना भवति तत्रापि नक्षत्रगणनायाः प्रयोगः क्रियते एवं नवविधकालमानानि मया संक्षेपतः अत्र उपस्थापितानि वर्तन्ते अत्र यत् ये याः कापि त्रुटयः सन्ति ताः त्रुटयः ममेव यः यत्किमपि तत्र वस्तुविषयः सम्यक्तया उपस्थापितः तदस्माकं गुरूणां प्रसादः अस्ति इति उक्त्वा विरमामि विस्तरात् धन्यवादः कालमानेषु इदानीं प्रायः सूर्यः चन्द्रः ये ग्रहाः सन्ति सूर्यः चन्द्रः एवं बृहस्पतिः एतेषां चलनेन मानसनिर्धारणं भवति किन्तु अन्येषां ग्रहाणां कुतः गणना नास्ति अर्थात् इदानीं सूर्यः चलति चन्द्रः चलति गुरुः चलति एवमेव कुजः अपि चलति भृगुः बुधः सर्वे चलन्ति तर्हि तान् आश्रित्य नाम तेषां ग्रहाणां चरणम् आश्रित्य किमपि मानं न प्रवर्तितं कुतः इति जातके तस्य प्रयोगः भवत्येव जातके भौमस्य सञ्चारस्य प्रयोगः अस्ति बुधस्य सञ्चारस्य प्रयोगः अस्ति कालमानेषु तथा न कृतम् अस्ति अस्माकं ऋषीणां तदभिमतं तत्र अभिमतं न स्यात् हा आचरणे तत्र न दृश्यते एतद्विषये अस्माकं गुरवः विशेषतया प्रायशः वदन्ति किं किमर्थं तदाश्रित्य अस्माकं अनुष्ठानं वा अथवा कार्यं नास्ति धर्मस्य धर्मस्य तत्र कारकः बृहस्पतिः उच्यते तत् तर्हि बृहस्पतिमानस्य प्रयोगः अस्ति सौरमानं यदस्ति तत् पृथिव्याः एव मानं भवति तत्र हा सूर्यस्य चन्द्रस्य गुरोः एवं त्रयाणाम् अस्ति कालमानेषु पुनश्च तेषां प्रयोगः जातके अथवा संहिताशास्त्रे उच्यते यदि अस्मिन् हा यथा साडेसाति ढय्या इति भवति खलु मम साडेसाति चलति ढय्या चलति शनिमानमस्ति नहीं चांद्रमाने नास्ति चांद्रराशिना गणना क्रियते तत् शनिमानमेव अस्ति एकस्मिन् राशौ शनेः सञ्चारः भवति किन्तु हा सार्धवर्षद्वयं किन्तु मानानां भेदः कथं सम्पादितः तत्र किं भेदकं किं स्यात् यतः इदानीं परिमाणं सर्वमपि चांद्रमानेन नाम चन्द्रस्य क्रियामाश्रित्येव खलु यथा तत्र पितृसम्बद्धं मानमुक्तं पक्ष तत्र पक्षद्वयात्मकः कालः यः अस्ति सः अहोरात्रः इत्युक्तमस्ति तत् भवति हा तर्हि तत्र भेदकम् इति किं सर्वं चान्द्रमानेनैव न गृह्यते शौरश्रावणचान्द्रमानानां तु इदानीं साङ्कर्यं जातं किल केषाञ्चित् चन्द्रस्य चन्द्रेण गणना भवति परन्तु तत्र सम्बन्धी अन्यः भवति चेत् तन्नाम्ना व्यवहारः अस्ति यथा पितुः सम्बन्धः अस्ति पितॄणां सम्बन्धः अस्ति इति कारणेन भिन्नत्वेन व्यवहारार्थम् अन्यस्य सम्बन्धः अपेक्षा अस्ति एवमेव एकं दिनम् इति वक्तुं तत्र मया तु अष्टमी कृष्णपक्षस्य अष्टमी पितॄणां प्रातःकालः एवम् अमावास्या मध्याह्नमेवं मया स्मरणं स्यात् तद् मध्याह्नम् अस्ति सत्यं वदन्ति तद् मध्याह्नकालः एव अस्ति सन्ध्याकालः इत्युक्तं सन्ध्या प्रातः सन्ध्याकालः अष्टमीद्वयम् अस्ति खलु कृष्णपक्षस्य सन्ध्याकालः एव अस्ति मध्याह्नकालः पौर्णमी मध्यरात्रिकालः मध्यरात्रिकालः एवम् अत एव अमावस्याः तिथेः स्वामी पितरः भवन्ति तस्मिन् दिने श्राद्धस्य महन् महत्त्वं वर्तते धर्मसिन्धौ निर्णयसिन्धौ अपि एवं मध्याह्नकालः कथं मध्यरात्रिः कथं न भवति अमान्तकालः मध्याह्नकालः एव किमर्थं काचन युक्तिः अस्ति वा युक्तिः तु स्यात् इदानीम् अन्धकारयुक्तः कालः रात्रिः भवेत् किल विधूर्धभागे पितुरु ऊर्ध्वभागे चन्द्रस्य उपरितनभागे पितरः सन्ति अस्माकं सूर्यचन्द्रयोर्मध्ये यदा सूर्य भूः मध्ये पृथिव्याः मध्ये यदा चन्द्रः आगच्छति तदा उपरि तत्र आगच्छति साक्षात् रवि माने पृथिव्याः तथा सूर्यस्य च मध्ये वर्ती चन्द्रः कदा भवति यदा अमान्तकालः भवति अमान्तकाले साक्षात्
चंद्रस्य उपरि सूर्यः भवति अस उपरि भागे एव पितरः वसन्ति अतः तेषां शिरसि एव सूर्यः भवति इति कृत्वा यथा अस्माकं मस्तकोपरि यदा सूर्यः आगच्छति तदा अस्माकं मध्याह्नकालः तथैव पितॄणां यदा शिरसि उपरि सूर्यः आगच्छति कदा आगच्छति अमान्तकाले एवं परिस्थितिः जायते तद् विपरीतं जायते पूर्णिमान्तकाले एषा एव युक्तिः तत्रैव तत्र पञ्चदशसु दिनेषु तत्र सूर्यस्य सम्बन्धः भवति अनुस्यूततया एवं एवं यदा अर्थात् पूर्णिमाकाले पूर्णिमायां किं भवति साक्षात् माने पृथिवीमध्ये भवति पृथिवीमध्ये तेन किम् अभवति सूर्यस्य समग्रः प्रकाशः अस्माकं माने परावर्त्य सत्यं पृथिव्याम् आगच्छति तत्र सम्पूर्णबिम्बः दृश्यते यतः षड्राश्यन्त्रे अर्थात् अशीत्यधिक एकशतमिते अंशान्तराले भवति चन्द्रः पूर्णिमायां मुख्यतया तत्र मध्याह्नकालः भवति यतः तेषां शिरसि सूर्यः भवति तस्मिन् दिने कस्मिन् दिने अमान्तकाले इति कृत्वा तेषां मध्याह्नकालः भवति हा द्वादशवादनं जायते अस्तु धन्यवादाः अन्ये पृच्छन्ति चेत् अस्तु इदानीम् अग्रे तत्र अद्य वेदार्थनिर्णयार्थमेव सभा इति भाति यतः वेदाङ्गे वेदार्थनिर्णयार्थं प्रवृत्ते शास्त्रे च विचाराः अत्र समायोजिताः वर्तन्ते इदानीं व्याकरणशास्त्रे वाक्यार्थः उपस्थापयन्ति तत्र डाक्टर् शिवकुमारी कटूरीवर्याः इकोयणचि इति सूत्रस्य प्रवृत्तिविचारः इति तत्रापि एताः सङ्गणकक्षेत्रे अत्यन्तं निष्णाताः सन्ति कुत्रचित् अन्तर्जालेपि एतेषां नाम दृष्टम् अतः तत्र यत् कृत्रिम किं विज्ञानम् अथवा मेधा आर्टिफिशियल् इण्टेलिजेन्स् इत्युच्यते तद्दृष्ट्या अयं विचारः एतैः इदानीम् उपस्थाप्यते अतः ताः तत्र प्रार्थ्यन्ते येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः नमस्सभायै साध्यक्षायै अद्य स्वीकृतः विषयः इको एनचि इति सूत्रस्य प्रवृत्तिविमर्शः इति सन्धिप्रकरणे प्रथमम् इदं सूत्रं सर्वैः अधीयते इति कृत्वा छात्राः सर्वे भवन्ति इति विचिन्त्य तथा आचार्यैः यदा पृष्टं तदा अयं विषयः चिन्तितः परन्तु आचार्यस्तरीयाः इत्येव अतः अत्र यद्यपि एऐ कृत्रिममेधा इति बहु प्रसिद्धम् अधुना गूगल् ट्रान्स्लेटर् इति विभिन्नासु भाषासु यत्किञ्चित् टेक्स्ट् अथवा मूलं यत्किञ्चित् दीयते तस्य अनुवादाय तासु तासु भाषासु वर्तमानानां नियमानाम् अवश्यम् आकलनं यन्त्रेणापि कर्तव्यम् इति प्रसिद्धमेव यथा मनुष्याः तान् अंशान् अवगच्छन्ति तथा यन्त्रमपि अवगच्छेत् तथैव सटीक् इति वदन्ति खलु निर्दिष्टं यद् तस्य अर्थः तदा एव समुपस्थितः भवति अन्यथा अनर्थः जायते अन्यथा अनर्थः एव जायेत इति अतः तत्र विभागान् यदि वयं पश्यामः वाक्यस्य अनुवादः वाक्ये अपि यथा आचार्यैः पाणिन्यादिभिः महर्षिभिः वाक्यान्वाद वाक्यस्य अन्वाख्यानम् अशक्यम् इति कृत्वा सारल्येन लाघवाय च पदविभागः पदे अपि पुनः प्रकृतिप्रत्ययविभागेन महच्छास्त्रम् अथवा महतः शब्दराशेः अन्वाख्यानम् आचार्यैः यथा कृतं तामेव पद्धतिं यदि यन्त्रानुवादेपि अनुसरेम तर्हि लाघवं भवेत् तत्रापि इति तस्मात् पाणिनिना उक्तानां सूत्राणाम् अन्वयः यन्त्राय कथं कर्तव्यः
इति विचारः अधुना इको एनर्जी इति अंशे उपस्थाप्यते। इको एनर्जी इति सूत्रं यदा शृण्वन्ति तत्र डीकोड इति यदा क्रियते इकः इति प्रत्याहारः वर्तते, तत्र प्रत्याहारबोधनमपि यन्त्रेण ज्ञातव्यं, तत्सर्वं प्राक्तनं, संप्रति केवलम् इको एनर्जी इति सूत्रस्यैव प्रवृत्तिविचारः, तस्य उदाहरणानि कानि भवितुमर्हन्ति इति। प्रसिद्धम् उदाहरणं दीक्षितेन दत्तं शुद्ध्युपास्यः मध्वरिः इत्यादीनि उदाहरणानि सन्ति। तत्र सुधी उपास्यः इति उदाहरणं प्रथमं किमर्थं पदयोः दर्शितं, कुतः पदमध्ये वा अपदान्तम् उदाहरणं न दर्शितम् अथवा धातूदाहरणं किञ्चित् न दर्शितम् इति कदाचित् प्रश्नाः छात्राणामपि भवितुमर्हन्ति, अस्माकं मनसि अपि भवितुमर्हन्ति। तत्र हेतुः कः इत्यपि अधुना उपस्थाप्यते यावच्छक्ति। इक् इति चेत् ई ऊरुलु इति वर्णाः सन्ति स्थानिनः, अच् इति अचि इति सप्तम्यन्तमिति कृत्वा ततः अव्यवहितपूर्वस्य इकः यणादेशः भवति इति तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रेण षष्ठीस्थाने योग इति परिभाषासूत्रसाहाय्येन च अयमर्थः लब्धः। इकारस्य कः वर्णः, यण्वर्णाः चत्वारस्सन्ति, इग्वर्णाश्च चत्वारस्सन्ति चेत् कस्य कः भवति इति, तत्रापि पुनः स्थानेन्दरतमः अथवा यथासङ्ख्यमनुदेशस्समानाम् इति परिभाषासूत्रद्वयेन अर्थः उपस्थाप्यते। इकारस्य यकारः, उकारस्य वकारः, ऋकारस्य रेपः, लिकारस्य लकारः इति। एवं चेत् इकारानन्तरम् अच् केषु केषु सन्दर्भेषु अस्ति इति यदि वयं प्रक्रियां पश्यामः तर्हि पदयोर्मध्ये द्वयोः पदयोः अपि इकारानन्तरम् अच् लभ्यते, यथा सुधी उपास्यः इति। सुधी अत्र समस्तमिदं पदं, पूर्वपदं सुधी इति, उपास्य इति उत्तरपदम्। इकारानन्तरम् उ इति अज्वर्णः द्वयोः पदयोः समासे सति अत्र दृश्यते। तथैव हरि औ इति प्रकृतिप्रत्यये विभागं वयं पश्यामश्चेत् तत्र हरि इति प्रातिपदिकात् औ इति प्रत्यये परेपि इकारानन्तरम् अच् दृश्यते। तथा श्री ईशः द्वयोर्पदयोर्मध्ये अत्रापि इकारानन्तरम् अच् दृश्यते। सम्भावना इकानन्तरम् अच् केषु केषु सन्दर्भेषु अस्ति इति उपस्थाप्यते, तत्र प्रवृत्तिः कुत्र, अन्यत्र कुतो न प्रवर्तते इत्यपि विचारः उपस्थाप्यते। तर्हि सुधी उपास्यः इत्यत्रापि ईगनन्तरम् अच्, हरि औ अत्रापि ईगनन्तरम् अच्, हरि अम् अत्रापि ई इति अनन्तरम् अ इति अज् वर्तते। तथैव श्री ईशः ईकारानन्तरम् ई इति अज् वर्तते। तथा भू इति धातोः लटि प्रथमपुरुषे एकवचने शब्विकरणे प्रत्यये कृते श आ इति अवशिष्टः, भू आ अत्रापि ऊकारानन्तरम् अच् दृश्यते। एवं सुधी औ ईकारानन्तरम् औ दृश्यते। तथैव श्रियौ सुधियौ इतोपि इयङादेशः उवङादेशः अत्रि इति शब्दात् ढक् प्रति एय इति आदेशे कृते अत्रि इति इकारानन्तरम् ए इति अच् दृश्यते। तथा अचोन्यति वृद्धि नी इति धातु ईकारः अनन्तरम् अक इति प्रत्ययांशः वर्तते, ईकारानन्तरम् आ इति वर्णः दृश्यते। एवम् ईकारानन्तरम् अज्वर्णाः, ऊकारानन्तरम् अज्वर्णाः, ऋकारानन्तरम् अज्वर्णाः प्रातिपदिकप्रत्ययेषु परेषु, प्रातिपदिकतद्धितप्रत्ययेषु परेषु, धातु कृत्प्रत्ययेषु परेषु, धातु विकरणप्रत्ययेषु परेषु, तिङ्प्रत्ययेषु परेषु, तथैव द्वयोः पदयोर्मध्ये समासे उपसर्गधातु एवं काम्बिनेशन्स् नाम सङ्घटनम् एवं भवितुम् अर्हति। तर्हि एतेषु सर्वेषु अपि इकः अनन्तरम् अच् सम्भवति, इगनन्तरम् अच् सम्भवति। तर्हि यणादेशः एतेषु सर्वेषु अपि भवितुम् अर्हति वा इति चेत् वयम् उदाहरणेषु केवलं सुधी उपास्य इत्यत्रैव नाम द्वयोः पदयोः समासे सति तत्र यणादेशं पश्यामः शुद्ध्युपास्यः इति। हरि औ अस्याम् अवस्थायां यद्यपि इकारानन्तरम् औ इति अज् वर्तते तथापि यणादेशप्राप्तिरस्ति अस्ति चेदपि यणादेशं न पश्यामः, कुतः इगनन्तरम् अच् तु वर्तते, कथं यणादेशो न इति यन्त्रेण यदा इको एनचि इति केवलं सूत्रम् एवं
यन्त्राय अस्माभिर्बोध्यते यदि पूर्वं इग्वर्णः अस्ति अव्यवहितपरः अज्वर्णः अस्ति तर्हि अव्यवहितपूर्वस्य अस्य इकः यण् भवति एतावन्मात्रं यदि यन्त्राय बोध्यते तर्हि तेन यन्त्रेण एतेषु सर्वेष्वपि यणादेशं कृत्वा अनिष्टानि रूपाणि दद्यात् दीयेत यथा भू आति इति वर्तमाने ऊकारानन्तरम् अकारः अस्ति इको एनचि इति प्रवर्तेत तर्हि भवति इति स्यात् एवं श्री ईशः इति वर्तमाने ईकारानन्तरम् ई इति वर्तते अतः यन्त्राय एतावत् बोधितम् इग् दृश्यते ई इति अच् दृश्यते अतः श्रीशः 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 इति स्यात् एवमेव हरि औ इति वर्तमाने गौर्यौ इव हर्यौ इति स्यात् हरि इति इष्टं रूपं तथैव हरि इति प्रातिपदिकात् अम्परे हर्यम् इति अनिष्टं रूपं स्यात् अतः एतेषु सर्वेष्वपि अनिष्टानि रूपाणि भवेयुः कदा इकोयनचि इति सूत्रस्य इक् अनन्तरम् अव्यवहितः अज् वर्तते चेत् यणादेशः भवति इति एतावन्मात्रम् उच्येत अतः कथं यन्त्रस्य अवगमनाय इदं स्पष्टं निर्दुष्टम् उत्तरं यदि औट्पुट् इति उच्यते तद्दद्यान्नाम अस्माभिः कीदृशः यत्नः कर्तव्यः इति चेत् अपवादं पुरस्कृत्य उत्सर्गस्य प्रवृत्तिर्भवति इति शास्त्रे प्रसिद्धिरस्ति अतः अपवादस्य स्थानानि निषेधस्थानानि च वर्जयित्वा अवशिष्टं यद् स्थानं तदीकोयनचि इति सूत्रस्य ईकारस्य अचि अव्यवहिते यणादेशप्रवर्तनाय अवशिष्टम् इति वक्तुं शक्यं तर्हि एतेषु सर्वेष्वपि सन्दर्भेषु अपवादाः के सन्ति इति विचारयामश्चेत् कुत्र इकारानन्तरम् अचि यणादेशः भवति इति यन्त्राय अन्तिमम् इन्पुट् अथवा यत्किञ्चित् देयं चेत् कथं देयम् इति चेत् तत्र अपवादानां विचारः एवं क्रियते श्री ईशः इत्यत्र सवर्णः अच् परः वर्तते अतः यणादेशः न भवति तर्हि किं देयम् अपवादः इक् सवर्णः इक् तर्हि यणादेशो न इति प्रथमः अपवादः इको एनजि इत्यस्य भवितुम् अर्हति तथैव हरि औ इति वर्तमाने इकारानन्तरम् औ इति अज् वर्तते तर्हि अत्र यणादेशः कुतो न इति चेत् प्रथमयोः पूर्वसवर्णः अतः इकोयनजि इति प्रवर्तनाय इदं द्वितीयं भवति तस्य व्यावर्तनाय कथं यदि इगन्तं प्रातिपदिकम् अनन्तरं प्रथमाद्वितीययोः अजादिप्रत्ययः तर्हि तत्र यणादेशो न सोऽपि ईगन्तः कीदृशः इति चेत् ह्रस्व ईकारान्तः न तु दीर्घ ईकारान्तः कुतः दीर्घ ईकारान्ते पुनः वयं यणादेशं पश्यामः गौरी औ इति वर्तमाने तत्र यणादेशः भवति गौर्यौ इति हरि औ इति वर्तमाने तु यणादेशः न भवति अतः ईकारः पूर्वं भवेत् अच् अनन्तरं भवेत् तत्र प्रातिपदिकप्रत्ययोः विषये चेदपि ह्रस्वदीर्घयोः पुनः भेदः वर्तते अतः दीर्घ ईकारानन्तरम् अजादिः प्रथमा अथवा अजादिः द्वितीयविभक्तिप्रत्ययः अस्ति चेत् यणादेशः भवति ह्रस्व ईकारानन्तरम् अजादिप्रत्ययः प्रथमा द्वितीया प्रत्ययो अस्ति चेत् पुनः यणादेशः न भवति तत्र पूर्वसवर्णदीर्घः भवति तथैव अम् प्रत्यये परे हरि अम् इति वर्तमाने अत्रापि ईकारानन्तरम् अज् वर्तते यणादेशः स्यात् इति चेत् यद्यपि प्रथमयोः पूर्वसवर्णस्य अपवादः वर्तते अमिपूर्वः अतः तस्य प्रवृत्तिर्भवति यणादेशः तु न भवति पूर्वरूपे एकादेशः भवति एवं यत्र घिसंज्ञा सम्भवति हरि ए इति वर्तमाने हरि ए घिसंज्ञानिमित्तकानि कार्याणि यत्र भवन्ति घिसंज्ञा ह्रस्व ईकारान्तस्य ह्रस्व ऊकारान्तस्य च नदीसंज्ञावर्जितस्य घिसंज्ञा भवति इति शेषोघ्यसखी इति सूत्रेण उच्यते अधिकः विचारः सामान्यतया उपस्थाप्य यद्यपि एकेन अंशेन पारिभाषिकानां शब्दानाम् उपस्थापनं प्रसङ्गस्तु भवत्येव सर्वेषां विवरणेन समयः अधिकः स्यात् इति कृत्वा तर्हि हरि इति यन्त्राः अवश्यं वक्तव्यं तर्हि इक् इति प्रत्याहारस्यापि को इक् ईवूरुलु वर्णाः सन्ति इति तदपि वक्तव्यं षष्ट्यन्तस्य अयमर्थः इत्यपि वक्तव्यं हा
तदा किं क्रियते हरि ए इति वर्तमाने हरि इति इकारः ए इति अजादि प्रत्ययः तर्हि अत्रापि अनादेशः स्यात् इति चेत् अत्र घिसंज्ञकत्वात् घेर्ङिति इति गुणः भवति इकारस्य अतः ए इति वयं प्राप्नुमः इकं न प्राप्नुमः यद्यपि इको एनचीति प्रवर्तनाय अपेक्षितं निमित्तं पूर्वं दृश्यते तथापि अनन्तरं यणादेश बाधकत्वेन घेर्ङिति इति अङ्गकार्यप्रवृत्त्या यणादेशाय अवकाशः नष्टः तथैव अनन्तरं भू आ धातुविषये धातुप्रत्ययविषये पश्यामश्चेत् काम्बिनेशन् तत्र भू इति धातोः अथवा नी इति धातोः शब् इति विकरणप्रत्यये कृते अ इति अवशिष्टः नी ईकारः अत्रापि ई इति अज्वर् इक्वर्णः अनन्तरम् अ इति अज्वर्णः अतः अत्रापि अनादेशः स्यात् इको एनजीति इति चेत् तत्र पुनः सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः यणपवादः भवति अतः यणं बाधित्वा गुणः क्रियते तस्मात् यणादेशबाधकत्वेन इदमपि वक्तव्यं भवति तत्र कथं वक्तव्यं यदि इगन्तम् अङ्गम् अजादिः प्रत्ययः परः अस्ति इदम् इगन्तमङ्गमपि धातुनिरूपितमङ्गं धातुप्रत्ययस्य धातोः अङ्गसंज्ञा वर्तते तर्हि तत्र यणादेशः न कर्तव्यः पुनः तत्रापि अपवादास्सन्ति बिभ्यति इति भवति बिभ्यति इत्यत्र यणादेशं कुर्मः तत्रापि कथं वक्तव्यं कित् ङित् प्रत्ययेषु तु यणादेशाय सम्भवः वर्तते चेत् भवति तद्भिन्नेषु गुणः प्रवर्तते किङिति च निषेधाभावात् गुणः प्रवर्तते इति कृत्वा तद्भिन्नेषु नाम धातुः इगन्तम् अनन्तरम् अजादिप्रत्ययः तर्हि तत्र यणादेशप्राप्तिर्वर्तते गुणस्य प्राप्तिरस्ति तस्य गुणस्यैव प्रवृत्तिर्भवति यणादेशं बाधित्वा हेतुः कः इति चेत् वार्णादाङ्गं बलीयः इति अङ्गकार्यस्यैव बलवत्वं भवति इति च उच्यते अतः धातुप्रत्यययोर्मध्ये अपि यणादेशाय कित्गीत् प्रत्ययेषु एव प्रवृत्तिर्वर्तते नान्यत्र पुनः यदि अनन्तरम् इगन्तम् अनन्तरं णित्रिणित् प्रत्ययाः वा सन्ति चेत् नी अक इति वर्तमाने नी इति ईकारः अनन्तरम् अक इति अकारः वर्तते अतः अत्रापि यणादेशाय यन्त्रेण यत्नः क्रियते ईको एनचि इति उक्तत्वात् तर्हि तत्र वृद्धिर्भवति अचोण्यति इति सूत्रम् ईको एनचि इत्यस्य बाधकं भवति अतः वृद्धिरेव भवति एवम् आत्रि एय इति वर्तमाने इकारानन्तरम् ए इति अज्वर्तते अत्रापि यणादेशः प्राप्नुयात् निमित्तसत्त्वादिति चेत् यस्येदि च इति सूत्रेण इकारस्य लोपः क्रियते भसंज्ञायां सत्याम् अजादिप्रत्ययेषु परेषु यादिषु प्रत्ययेषु च परेषु स्वादिषु असर्वनामस्थानेषु पूर्वस्य भसंज्ञा उक्ता तर्हि भसंज्ञायां यादयः अपि प्रत्ययाः निमित्तास्सन्ति अजादयः अपि प्रत्ययाः निमित्तास्सन्ति इको एनजि इत्यस्य प्रवृत्तिः अजादिषु प्रत्ययेषु भवित इति कृत्वा यत्र भसंज्ञा अजादिषु प्रत्ययेषु परेषु वर्तते पूर्वं च इगन्तं प्रातिपदिकमस्ति तर्हि तत्र इको एनजि न प्रवर्तते तथैव इकोसवर्णे शाकल्यस्य ह्रस्वश्च इत्यपि अस्ति चक्री अत्र यणादेशः प्राप्तः प्रकृतिभावोऽपि भवति ह्रस्वविधानसामर्थ्यादिति कृत्वा इदमपि इकोयनचि इत्यस्य बाधकं भवति अतः एतान् सर्वान् अपि बाधकान् विचार्य एतद् अतिरिक्तेषु स्थानेषु इकोयनचि इति सूत्रेण ईकारस्य ह्रस्वस्य दीर्घस्य वा ईकारस्य गुणः यणादेशः विधीयते इति वक्तव्यं चेत् ते के सन्दर्भास्सन्ति ईकारान्तं प्रातिपदिकं घिसंज्ञानिमित्ताभावं प्रातिपदिकं तथा कित्ङित् प्रत्यये परे धातु अङ्गं प्रातिपदिकं तथा उपसर्गधातुप्रातिपदि यत्र सम्भवति उपसर्गः धातुश्च यत्र भवति एवम् एतेषु संहितायां सत्याम् इको एनचि इति सूत्रेण यणादेशः कर्तुं शक्यते अन्यत्र तु तस्य अपवादास्सन्ति इति कृत्वा यणादेशबाधकाः एव ते भवन्ति इति तस्मै केवलम् इकार ईकारविषये निर्दिष्ट फलसाधनाय एतावन्तः अपवादाः सर्वेपि वक्तव्याः भवन्ति तथैव उकारविषये ऋकारविषयेपि बहवः अपवादाः सन्ति तत्र अचोन्यति एवं ऋकारस्य कर्ता कर्तारौ कर्तारः इत्यादि श्रुतोङि सर्वनामस्थानयोः इति गुणः तथैव उकारे ईकारे च जसि च ह्रस्वस्य गुणः
ह्रस्वस्य गुणः अत्र न प्रवर्तते सम्बुद्धो एव भवति जसि च इति सूत्रेण विधीयमानः गुणः एतेषु सर्वेष्वपि यणः प्रवृत्तये निमित्तानि सन्ति तथापि तस्य अपवादाः वर्तन्ते इति अपवादान् विचार्य अनन्तरं सामान्यस्य प्रवृत्तिः यणादेशस्य इति वक्तव्यं भवति इति उक्त्वा ईकारस्य विषये एव अत्र विचारितम् इतोपि उकार उकार ऋकार ऋकार विषये वक्तव्यमस्ति परन्तु समयः निर्दिष्टे समये यत्तम् अवकाशं दत्तवद्भ्यः सर्वेभ्यः अपि धन्यवादान् वितनोमि घिसंज्ञानिमित्तकं कार्यं तत्र नास्ति खलु ईकारस्य घिसंज्ञानिमित्तकं कार्यं यदि नास्ति तर्हि अनादेशः यणादेशस्य वा प्रकृतिभावः यः अस्ति सः एकः तत्सदृशः ह्रस्वविधानसामर्थ्यात् प्रकृतिभावः प्रगृह्यसंज्ञायां सत्यां पुलतप्रगृह्याः अचिनित्यम् इति प्रकृतिभावेन प्रकृतिभावः यः अस्ति सः तत् सदृशः यद्यपि निषेध इति मुखेन नोक्तं कुतः वक्तुं न शक्यते निषेधस्य निषेध्यं किम् इति विशिष्य वक्तव्यं भवति अस्यां परिस्थितौ यद्यत् प्राप्तं तन् निषिध्यते इति वक्तुं प्रकृत्या भवति इति उच्यते कदाचित् इदं यण् प्राप्तः स्यात् अन्यो वा सवर्णदीर्घोपि प्राप्तः भवेत् अतः अस्यां परिस्थितौ यत्र प्रगृह्यसंज्ञा भवति तत्र प्रकृतिभावः इति उच्यते तत्र प्रकृति प्रगृह्यसंज्ञायाम् इदमिदं प्राप्तं तन्मास्तु इति वक्तव्यं चेत् निषेध्यं सर्वं प्रत्येकशः स्वीकर्तव्यं भवति अन्यथा प्रगृह्यसंज्ञाविधायकैः सहैव प्रगृह्यसंज्ञाम् अनुक्त्वा निषेधमेव ईदूदे द्विवचनं प्रगृह्यमिति यदुक्तम् ईदूदे द्विवचने यणः न यण् सवर्णदीर्घः सवर्णदीर्घस्य निषेधः न स्यात् सर्वत्र एवं भवति न अन्यत्र तु निषेधस्य निषेधरूपः अपि अपवादः न धातुलोपा अर्धधातुके किञ्चित् च यत्र तदेव आचार्यैरुत्तरीत्या लाघवेन अपवादे तद्विचार्यैव उत्सर्गस्य प्रवृत्तिः इति वदन्ति यत्र साक्षात् कुत्रचित् कृतं वा एवं रीत्या एवं सर्वं विशेषणानि संयोज्य केषुचित् तादृशं किञ्चित् साधनं निर्मितं वा यतः अस्ति संस्कृत टूल्स् इति संस्कृत वर्ल्ड् डाट् काम् इति धवल् पटेलेन यद् निर्मितं तत्र आवाभ्यां तत्रैव दृष्टं नाम तत्र एवं सूत्राणां प्रवृत्तिः कथं भवति इति तैः शङ्का कृता चेत् यावत् शक्यं तदा पट्टिका निर्मिता वान्तोयि प्रत्यये अस्माभिः यत् लेखनादिकं तत्र निर्मितमस्ति तत् तत्र स्थापयामश्चेत् तत्र ये दोषाः सन्ति एवं रीत्या तावन्न सम्पन्नं तावन्न सम्पन्नम् सर्वविधं योजनीयं भवति वार्तिकं वार्तिकमुखेन न योजयन् नाम तत्रापि द्विधा अस्ति प्रक्रियां प्रदर्शयेदिति एकः विकल्पः अन्तिमं यत् सिद्धं तत् पर्याप्तम् इति वदन्ति चेत् सः यदि तावद् पर्याप्तं यदा परीक्षायामपि अन्तिमं रूपं कण्ठस्थीकृत्य लिखन्तु डेटा केवलम् अपेक्षितं तर्हि डेटा दीयते तत्र डिरवेश् तत् प्रक्रिया नापेक्षिता प्रक्रिया अपि यन्त्रेण दर्शनीया इति यदि चिन्तयन्ति तदा वार्तिकं वार्तिकरूपेण वक्तव्यं भवति अवश्यं यथा छत्वमीति वाच्यं सर्वं यदि क्रियते किञ्चित् तथा विशेषप्रयोगान् विहाय तत्रत्य सूत्रान् विहाय सामान्यतया यद्यपेक्षते क्रियते चेत् बहूनाम् उपकाराय भवति
नास्ति न वदामि किन्तु किञ्चित् यदि कुर्मः तर्हि तस्य फलं तु अग्रे पुनः परिष्कारः भवत्येव एतादृशं साधनं क्रियते चेत् सर्वे उपयोक्तुं शक्नुवन्ति उपयोगी यः कोऽपि वा भवतु उपयोक्ता यः कोऽपि वा भवतु यन्त्रं सर्वस्मै निर्दिष्टं सः विद्वान् वा स्यात् मूर्खो वा स्यात् स्थलानि उक्तानि खलु तानि अपवादस्थलानि कानि इत्युक्तौ सूत्रं वार्तिकञ्च आदाय अपवादस्थलानि वयं तद्यन्त्राय बोधनीयमिति अधुना छात्राय इदानीं अन्ये ग्रन्थाः न द्रष्टव्याः तथा न इदानीं भवद्भिः उक्तम् अवगतम् इदानीं किं भवति सर्वत्र सङ्गणकक्षेत्रेषु एवं भवति यदा किञ्चित् तत्र तन्त्रांशः निर्मीयते कश्चन तदानीं तत्र 100% इदं कार्यं करोति इति नास्ति किन्तु एवं यदि क्रियते अग्रे पुनः तस्य परिष्कारः कर्तुं शक्यते तत्रापि पुनः केवलं पाणिनीयमनुसृत्य इत्येव न प्रक्रियायां यत्र लाघवमस्ति तदनुसृत्यापि कुर्वन्ति बहवः शर्ववर्मणः व्याकरणमाश्रित्य तत्र प्रक्रिया लाघवं वर्तते क्वचित् अतः तथा अस्तु धन्यवादाः भवताम् अस्तु समय इदानीम् एतावता सर्वेषां तत्र वाक्यार्थः अवसितः इदानीम् आध्यक्ष्याणां भणितिः अवशिष्टा वर्तते अस्माकं परिसरस्य निदेशकवर्याः अत्र आध्यक्ष्यपदे विराजन्ते ते च कालज्ञाः अतः तानहं सम्प्रार्थये तैः विषयोऽपि सूचितः अस्ति ग्रहबलमीमांसा इति अतः ग्रहबलस्य परीक्षा अपि भवति अतः एवं तस्मात् तानहम् अनुरुन्धे स्वकीयवाक्यार्थ उपस्थापनपूर्वकम् आध्यक्ष्य भाषणम् उपस्थाप यं शैवा समुपासते शिवेति ब्रह्मेति वेदान्तिनो बौद्धा बोधेति प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैनशासनरता कर्मेति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः शारदा शारदां भोजवदना बदनाम्बुजे सर्वदा सर्वदा अस्माकं सन्निधिं सन्निधिं कुर्यात् सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम मान्यमान्याः अस्माकं मध्ये विराजमानाः सम्मान्याः इदानीं प्रायः कार्यान्तरात् गताः सन्ति अस्माकं सह निदेशकाः आचार्याः चन्द्रकान्तमहोदयाः पुनश्च बागवर्धनी सभायाः विद्वांसः अधिकारिणः सदस्याः तत्र आचार्याः वेङ्कटेश ताताचार्यमहोदयाः शिवकुमारी आचार्या शिवकुमारी काटुरीमहोदयाः पुनश्च ब्रजेश पाठकमहोदयाः
सम्मान्याः आचार्याः गणेश ईश्वर भट्ट महोदयः संचालकः पुनः सम्मुखे विराजमानः अस्माकं मित्राणि विद्वांसः प्रियांसः छात्राः छात्र्याः अत्यन्तं अवसरोऽयम् अस्माकं कृते महत्वपूर्णः अस्ति यतः काचित् परम्परा वाक्यार्थ परिषत् परम्परा अत्र सञ्चालिता अस्ति तत्रापि प्रथमम् अधिवेशनम् इदानीं जायमानमस्ति तत्रापि मया अवसरः इदानीं प्रदत्तः अधिकारिभिः एतदर्थं धन्यवादं ज्ञापयामि किमपि वक्तव्यमस्ति तत्र ग्रहवलमीमांसा इति विषयमधिकृत्य किमपि उच्यते वयं सर्वेपि जानीमहे यत् ज्योतिषशास्त्रं लोकोपकारकं शास्त्रं विद्यते तत्र ज्योतिषशास्त्रं नाम कालविधानशास्त्रं ग्रहशास्त्रम् इत्यादिकं कथ्यते तत्र प्रायः सन्यासिनः भवन्तु पारिवारिकाः भवन्तु विद्वांसाः भवन्तु निर्धनाः भवन्तु साधनाः भवन्तु ये केचित् सन्ति अस्मिन् खलु भूतले सर्वेषां हृदये जिज्ञासा भवति मम भविष्यं कीदृशम् अस्ति मम जीवनं मम आयुः कथमस्ति इत्यादिकं बहुविधं चिन्तनं मनसि आगच्छति तत्र तेषां समेषामपि समाधानं ज्योतिषशास्त्रमेव भवति अत एव अस्य अत्यन्तं महत्वपूर्णं स्थानमस्ति नेतृत्वं कथितं ज्योतिषशास्त्रस्य वेदपुरुषस्य नेतृरूपमङ्गमिदं शास्त्रमस्ति तत्र ज्योतिषं शब्दश्रवणेन एव ज्ञायते यत् ज्योतिषं नाम ज्योतिषां ग्रहनक्षत्रादीनां गतिस्थित्यादिकम् अधिकृत्य शास्त्रमस्ति इदं तत्र ग्रहनक्षत्रादीनां एव महत्वपूर्णा भूमिका भवति भविष्यकथने कालसाधने तत्र सर्वप्रथमं ग्रहाः एव स्मर्यन्ते वस्तुतः ग्रहाधीनं जगत्सर्वम् इति सर्वेपि जानन्ति ग्रहाधीनं जगत्सर्वं ग्रहाधीनाः नराः वराः बृहत्पाराश्रे महर्षिपराशरेण उक्तं तत्र इदानीम् इतः पूर्वं चर्चा जाता आसीत् विद्वद्भिः चर्चितं यत् सर्वेषां तथा सौरमानं चान्द्रमानम् इत्यादिकं महत्वपूर्णम् अस्ति सर्वेषां ग्रहाणां पक्षतः सर्वेषां ग्रहाणां माध्यमेन तत्र कालविचारः कथं न क्रियते अत्र ग्रहवलमीमांसायां तथा किमपि वक्तव्यम् उचितमस्ति यत् जानन्ति भवन्तः यत् सूर्य आत्मा जगतस्तस्थुषश्च अचन्द्रमा मनसो जातः अत्र वेदाः प्रमाणमस्ति यत् समग्रस्य जगतः आत्मा कः सूर्यः अस्ति पुनश्च मनः कः चन्द्रः अस्ति कथं यस्य यथा प्रभावः भवति भवतु नाम नभोमण्डले असङ्ख्याकाः बिम्बाः असङ्ख्याकानि बिम्बानि उभय लिङ्गशब्दः अस्ति विद्यन्ते
किंतु सर्वेषां बिंबानां नास्ति उल्लेखः ज्योतिषशास्त्रे। समुद्र मध्ये तत्र रत्नानां निचयः अस्ति, किंतु यत् रत्नम् अत्यन्तं महत्वपूर्णम् अस्ति तस्यैव ग्रहणं क्रियते जनैः, न तु यथा यत् किमपि अस्ति तत् सर्वं गृह्यते। तथैव अत्र ग्रहाणां मध्ये असंख्य माने असंख्याकाः ग्रहाः सन्ति, किंतु तत्र सर्वे माने बिम्बानि सन्ति, किंतु तेषु बिम्बेषु यानि महत्वपूर्णानि बिम्बानि अस्माकं मानवानां कृते पृथिव्याः कृते सन्ति, येषां प्रभावः अत्र प्रत्यक्षम् अनुभूयते, तेषाम् एव बिम्बानां तत्र उल्लेखः अस्ति ज्योतिष माने प्रमुखरूपेण। तत्र ग्रहाः तथा नक्षत्राणि द्विविधानि बिम्बानि सन्ति। ग्रहाः नाम ग्रहः इत्यनेन गृह्णातीति ग्रहः, अर्थात् स्वगत्या यत् बिम्बं नक्षत्रं गृह्णाति स्वग्रहः कथ्यते। अर्थात् नक्षत्रं नाम किं? नक्षत्रं नाम स्थिरपदार्थः अस्ति। यत् बिम्बं स्थिरम् अस्ति, यानि बिम्बानि स्थिराणि सन्ति तानि सर्वाणि नक्षत्रपदवाचकानि। नक्षरतीति नक्षत्रं, यतः निश्चलानि बिम्बानि तानि सन्ति, अत एव तेषां बिम्बानां नक्षत्र शब्देन तत्र चर्चा विहिता अस्माकं प्राच्यैः। तथा तत्र तेषु बहुषु बहुविधेषु बिम्बेषु यानि बिम्बानि चलानि सन्ति माने स्वगत्या चलन्ति यानि बिम्बानि तेषां बिम्बानाम् एव ग्रहत्वं, यतः ते गृह्णन्ति नक्षत्ररूपं पदार्थम्। अत एव एवमेव माने एष एव भेदः अस्ति ग्रहेषु तथा नक्षत्रेषु। अस्तु, अत्र इदानीं समयः अपि बहु जातः अस्ति, तत्र ग्रहबलविषये किमपि वक्तव्यमस्ति। तत्र ग्रहाधीनं जगत् सर्वं यदि चेत् ग्रहाः एवं प्रभाववन्तः सन्ति, येषां प्रभाववशात् समग्रमपि जगत् व्याप्तम् अस्ति, तेषां ग्रहाणां प्रभावः सर्वदैव सर्वत्र सर्वेषु जनेषु व्यक्तिषु समानः एव आपतति वा नैव? तत्र ग्रहेषु अपि बलवत्ता भवति, अर्थात् जन्मकालिकग्रहस्थित्यनुरोधेन तत्र विचारणीयः भवति यत् कस्यापि जन्माङ्गचक्रे कस्यापि जन्मसमये कस्यापि प्रश्नसमये कस्य ग्रहस्य का स्थितिः अस्ति, तत्र बलम् अस्ति न वा, तस्य ग्रहस्य किं बलमस्ति, अधिकम् अल्पं न्यूनं, एवं तद् बहुविधं, यथा अस्माकं शरीरे बलं भवति बहुविधं बलं भवति, रूपबलं धनबलं ज्ञानबलं विद्याबलं एवं माने सम्पर्कजलं दृष्टिबलं दृष्टि माने अर्थात् कश्चन एवं दुर्बलः इव प्रतिभाति किन्तु तस्य सम्पर्कः महता जनेन यदि साक्षात् अस्ति तदा सः माने दृष्टिपथे आगच्छति यत् अत्यन्तं दुर्बलः अस्ति किन्तु सः अत्यन्तं बलवत् इव कार्यं करोति। तथैव ग्रहेषु अपि बहुविधं बलं भवति। सामान्यतया जनाः पश्यन्ति यः अन्तः ज्ञानं न धारयति सः पश्यति यत् अहो किं कुर्वन्ति ग्रहाः सर्वे, यस्य केन्द्रे बृहस्पतिः, अस्य जन्माङ्गचक्रे केन्द्रे एव गुरुः अस्ति, भवतु नाम भवान् तु राजा भविष्यति, धनवान् भविष्यति, किन्तु भवतु तत्र तस्य जन्माङ्गचक्रे गुरोः का स्थितिः अस्ति,
वस्तुतः बहुविधं बलं भवति तत्र बलवत्ता कियति अस्ति तस्य पार्श्वे तत् अवश्यमेव विचारणीयम् एवमपि भवति केन्द्रे अस्ति गुरुः किन्तु यदि सः बहुविध बलेषु निर्बलः यदि अस्ति गुरुः किमपि न करोति भिक्षाटनं कर्तुं शक्नोति सः यदि चेत् गुरुः बलवान् नास्ति एवमेव सर्वेषु ग्रहेषु तत्र बलाबल विचारः अपेक्षितः भवत्येव केवलं केन्द्रे अस्ति नास्ति एतद् अवलोकनेनैव निर्णयः न भवितुमर्हति तत्र बहु इदानीं समयाभावः अस्ति संक्षेपेण वक्तुम् इच्छामि यत् बहुविधानि बलानि यथा अस्माकं बहुविधानि बलानि भवन्ति तथैव ग्रहे ग्रहाणामपि बहुविधानि बलानि भवन्ति तत्र यथा दृष्टिबलं स्थानबलं दिग्बलं कालबलं पक्षबलं त्र्यंशबलं वर्षेशादिबलं आयनबलं चेष्टाबलं निसर्गबलं युद्धादिबलं च एवं बहुविधानि बलानि सन्ति तत्र दृष्टिबलं कश्चित् ग्रहः गुरुः अस्ति भवतु नाम तस्य पार्श्वे स्वकीयं बलम् अस्ति न वा किन्तु तस्य उपरि यदि तथा भूतानां ग्रहाणां यदि दृष्टिः अस्ति तदा एकं बलं यथा अस्माकं पार्श्वे अस्माकं बलं साक्षात् नास्ति धनं नास्ति किन्तु सम्पर्कः तथा अस्ति कश्चित् महान् नेता अस्ति प्रधानमन्त्री अस्ति तेन सह साक्षात् सम्पर्कः अस्ति मम तस्य दृष्टिः मदुपरि साक्षात् अस्ति तदा किं भवति तत् महान् बलशाली भवति सः जनः तथैव ग्रहेषु अपि लग्नम् अस्ति लग्नं लग्नोपरि केषां ग्रहाणां दृष्टिः अस्ति यदि चेत् सभग्रहाणां दृष्टिः अस्ति तदा स्वाभाविकं तत्र दृष्टिजन्यं बलम् आगच्छति तत्र लग्ने अर्थात् लग्नात् यद्यत् विचार्यते तत्सर्वं सुदृढं भविष्यति लग्नात् शरीरवर्णचिह्नायुर्वयोमानं सुखासुखं जातिः शीलं च मतमान् लग्नात् सर्वं विचिन्तयेत् त लग्नात् एतत् सर्वं विचारणीयं त लग्नोपरि ग्रहदृष्टिः अस्ति न वा तथा अस्तु स्वग्रहः यः पश्यति स्वग्रहः बली अस्ति भवतु नाम गुरुदृष्टिः अस्ति लग्नोपरि गुरुदृष्टिः अस्ति किन्तु तस्य गुरोः बलं कीदृशमस्ति इत्यपि विचारणीयं यः पश्यति ये यस्य दृष्टिः अस्ति तत्र स्वकीयं बलम् अस्ति न वा एतद् विचारणीयम् अपि अत्यन्तं महत्वपूर्णं भवति एवं तत्र दृष्टिबलं तथैव स्थानबलमपि भवति कुत्र स्थितः अस्ति ग्रहः यथा किं कुर्वन्ति ग्रहाः सर्वे यस्य केन्द्रे बृहस्पतिः सामान्यतया सर्वे जानन्ति यत् केन्द्रे यदि गुरुः अस्ति तदा बलवान् तस्य माने तस्य कुण्डली बलवती अस्ति इति सामान्यतया अस्तु तत्स्थान अर्थात् केन्द्रे यदि गुरुः अस्ति तत्स्थानजनबल्यं तत्र अस्ति एवं तत्र स्थानबलम् अपि अपेक्षते पुनश्च दिग्बलम् अस्ति दिग्बलं नाम कः ग्रहः कुत्र स्थित जन्माङ्गचक्रे कुत्र स्थितः अस्ति पूर्वदिशि पश्चिमदिशि उत्तरदिशि दक्षिणदिशि तत्र दिक्शब्देन पूर्वपश्चिम यथा अस्माभिः ज्ञायते तथा नास्ति लग्नं पूर्वदिक् भवति यत्र लग्नपमण्डलं कुजे अर्थात् यत्र लग्नं भवति अर्थात् प्रथमभावः तदेव पूर्वदिक् उच्यते अर्थात् पूर्वदिशि केचन ग्रहाः पूर्वदिशि अर्थात् लग्ने स्थितः यदि स्थिताः भवन्ति तदा बलशालिनः भवन्ति एवं विचारः अस्ति यदि चेत् यदि पूर्वस्यां दिशि अर्थात् लग्ने कश्चन ग्रहः स्थितः अस्ति किन्तु सः तु बलवान् किन्तु यदि सः तस्य तस्मात् स्थानात् साक्षात् विपरीतभागे अर्थात् सप्तम भावे यदि सग्रहः स्थितः अस्ति तत्सः निर्बलः भविष्यति अर्थात् स्थानबलं तस्य पार्श्वे नास्ति इति एवं विचार्यते तस्य गणना अपि क्रियते त एवमेव तत्र कालबलम् अस्ति कश्चित् ग्रहः दिने बली भवति कश्चित् सन्ध्यायां भवति कश्चित् रात्रौ भवति तत् अत एव कालबलमपि ग्रहस्य एकं बलं भवति तस्य विचारः अपि अत्यन्तं सूक्ष्मतया गणितमाध्यमेन क्रियते इदानीं तु सामान्यतया इदानीं वच्मि एवमेव पक्षबलं केचित् ग्रहाः कृष्णपक्षे बलिनः भवन्ति केचित् शुक्लपक्षे बलिनः भवन्ति पुनः
हाँ सत्यम सत्य हाँ शुभग्रहाः शुक्लपक्षे पापग्रहाः कृष्णपक्षे बलिनः भवन्ति सत्यम् एवमेव त्रयंशबलं दिनस्य तृतीयांशः तृतीय माने त्रयः भागाः कर्तव्याः भवन्ति तत्र प्रथमांशे द्वितीयांशे तृतीयांशे एवं ग्रहाः बलिनः भवन्ति केचित् प्रथमांशे केचित् द्वितीयांशे केचित् अन्तिमे त्रयंशे एवमेव रात्रौ अपि एवं तत्र पक्षबलमपि द्रष्टव्यं भवति एवं वर्षेशादिबलमपि अस्ति वर्षेशादिबलं नाम कश्चित् ग्रहः वर्षेशः अस्ति कस्यचित् माने वर्षेशः अस्ति तत्तज्जन्यं बलम् अर्थात् वर्षारम्भकाले यद्दिनं भवति स वर्षेशः यदि अस्ति तज्जन्यं बलं पुनः मासजन्यं मासेशजन्यं बलं पुनः दिनजन्यं बलं पुनः होराजन्यं बलं तत्र होराजन्यं बलं तु सर्व प्रमुखं भवति अधिकं बलं तत्र मन्यते ते एवं तत्र पक्ष वर्षेशादिबलं पुनः आयनबलमस्ति आयन आयनं नाम उत्तर उत्तरायणं दक्षिणायनम् अर्थात् अत्र आयन बल वलन विषये तत्र सामान्यतया तु अयनं भवति उत्तरायणं दक्षिणायनं यत् उत्तरदिशि सूर्यस्य यदा गमनं भवति दक्षिणदिशि यदा गमनं भवति तदा उत्तरायणं दक्षिणायनं कथ्यते किन्तु अत्र ग्रहबल विचारे तत्र उत्तरगोले यः भवति उत्तरायणे दक्षिणगोले यः ग्रहः भवति दक्षिणायने इति तत्र मन्यते तदनुरोधेन पुनः तस्य ग्रहस्य बलं भवति एवमेव चेष्टाबलम् अस्ति चेष्टाबलं तु गणितीयं गणितीयः विषयः अस्ति तत्र मध्यमग्रहानयनं क्रियते स्पष्टग्रहानयनं कृते तयोः द्वयोः योगः क्रियते पुनः अर्धं क्रियते पुनः शीघ्रोचित तस्य योगः वियोगः क्रियते तदा चेष्टाबलं ज्ञायते गणितीय सम्पूर्णतया गणितीयः पक्षः अस्ति अस्तु एवमेव निसर्गबलम् अस्ति यत् कस्य अपेक्षया सामान्यरूपेण निसर्गबलं नाम शारीरिकं बलं बिम्बीयं बलं तत्र सूर्यः सर्वतः बलि अस्ति तदनन्तरं चन्द्रः अस्ति सर्वतः निर्बलः ग्रहः अस्ति ग्रहेषु मन्दः शनिः एवमेव तत्र तेषां सर्वेषां ग्रहाणां निसर्गबलविचारः अपि क्रियते एवम् एवमेव अन्ते भवति युद्धादिबलम् एतस्य बलविचारस्य सम्यक् विवेचनमस्ति तत्र केशवीजातकपद्धतौ अत्यन्तं सूक्ष्मविचारः अस्ति तत्र गणितीयविचारः तत्र अयुद्धादिबलमपि अस्ति भवतु नाम बहुविधं बलं भवति किं युद्धं नाम द्वयोर्ग्रहयोर्मध्ये कदाचित् युद्धस्थितिः भवति युद्धं भवति युद्धं नाम ग्रहाः तु स्वस्वकक्षासु भवन्ति किन्तु यदा राशंसकलाविकलाभिः समानौ कौचित् ग्रहौ भवतः तदा तयोर्मध्ये युद्धं भवति तत्र कश्चित् एकः जयी भवति कश्चित् पराजयी भवति तस्यापि विचारः अस्ति तत्र तदनुरोधेन अपि किमपि बलं वर्धते यः बलि भवति तस्य बलवृद्धिः भवति कियद् बलं वर्धते इति तु गणित माध्यमेन ज्ञायते यः पराजितः भवति तस्य बलह्रासः भवति तत्रापि विशिष्य दृष्टिबलम् अपि प्रभावितं करोति अर्थात् जयोः ग्रहयोः युद्धं भवति तयोः ग्रहयोः उपरि केषां ग्रहाणां दृष्टिः भवति तत्र माने शुभग्रहाणां दृष्टिः यदि अस्ति तदा बलवृद्धिः भवति तत्र यथा युद्धसमये द्रष्टारः भवन्ति यस्य पक्षे बहवः जनाः भवन्ति ओहो एवम् उत्साहं वर्धयति तदा किमपि बलं तस्य वर्धते तथैव अत्र ग्रहयुद्ध विचारे अपि तत्र दृष्टिविचारः अन्तः दृष्टिविचारः भवति एवं बहुविधानि बलानि भवन्ति एतेषां सर्वेषां बलानां तु विवेचनं तु मन्ये आदिनं कर्तुं शक्यते अस्तु अधिकं समयं न स्वीकरोमि अत्र यदि कश्चित् काचित् जिज्ञासा भवति चेत् कर्तुं शक्यते
आचार्यः तत्र गणितागतस्य उच्चस्य फलिते स्वीक्रियमाणस्य उच्चस्य किमपि हा उच्चबलविचारे नैव गणितागते उच्चं भिन्नं भवति खलु गणिते सत्यं फलिते भिन्नं स्वीक्रियते सत्यं उभयोः सम्बन्धः कोऽपि अस्ति वा तत्र सम्बन्धः नास्ति अत्र अस्ति किम् अब सूर्यादि तुंगर्क्षमजो क्षणक्र कन्याकुलीरांत तुला लभई स्युः आचार्य आचार्यैः केनचित् आचार्येण नोक्तम् अपि तु ऋषिपरम्परा अस्ति अस्माकं तत्र ऋषयः यदुक्तं ऋषिभिः यदुक्तं यत् मेषस्य दशमे दशभिः अंशैः सूर्यः उच्चस्थः भवति वस्तुतः इदानीं मिथुने उच्चमस्ति किन्तु तत्र ऋषिवाक्ये बलमस्ति तस्य प्रभावः इदानीं यावत् दृश्यते इदानीं वस्तुतः गणितीया स्थितिः अस्ति जो वस्तुति सिद्धान्त ज्योतिषशास्त्रानुसारेण सर्वेषाम् उच्चस्थानानि अपि परिवर्तितानि भवन्ति भवति यतः उच्च भगणाः अपि सन्ति अर्थात् राउण्ड् पूरयति सः किन्तु अस्माकं मने ऋषिवाक्यं वेदवत् प्रमाणम् इति अस्ति यत् ऋषिभिः उक्तं यत् मेषस्य दशभिः अंशैः सूर्यः उच्चफलं ददाति इदानीमपि तथैव ददाति मने वैज्ञानिकानां यत् चिन्तनमस्ति सार्वकालिकं चिन्तनं नास्ति अरे इदानीं प्लूटो ग्रहः आपतितः ऋषयः इदानीम् अस्माकं ऋषयः प्लूटो विषयकः कश्चित् ग्रहः अस्ति एवं नोक्तवन्तः किन्तु इदानीं वैज्ञानिकाः कथ उक्तवन्तः ओ प्लूटो अपि ग्रहः अस्ति सः अपि चलति अरे भूमण्डले तु अनन्तानि बिम्बानि चलन्ति वस्तुतः किन्तु तेषाम् एव परिगणना अस्माकं ऋषिभिः कृता येषां वस्तुतः प्रभावः दीर्घकालिकः चिरकालिकः शाश्वतः प्रभावः भवति तेषामेव तत्र उल्लेखः का अस्माकं ऋषीणां वाक्य वाक्यमेव प्रमाणमस्ति यथा सङ्क्रान्तिविचारे अपि तथैव अस्ति सायनसङ्क्रान्तिः निर्यणसङ्क्रान्तिः वस्तुतः इदानीं आधुनिकैः कथ्यते एवं प्राच्याः एवं पण्डिताः ये सन्ति तत् सायन निर्यण माध्यमेनैव फलादिशं कुर्वन्ति कथं नहि तत्र भवतु नाम गोलसन्धिः परिवर्तितः अस्ति न तु मेषादिबिन्दुः परिवर्तितः अस्ति यदा सृष्टिः सृष्ट्यारम्भः जातः तदा यत्र गोलसन्धिः आसीत् तत्रैव मीषादिः अपि आसीत् इदानीं तत्र परिवर्तनं जातमस्ति पुनः कालान्तरे मीषादौ एव गोलसन्धिः आगमिष्यति ता अस्माकं ऋषयः मेषे यदा सूर्यः भवति एवं फलं भवति एवं लिखितवन्तः अतः मेषसङ्क्रान्तिजन्यः सायनमेषसङ्क्रान्तिजन्यः फलादेशः अस्माकं ऋषिभिः न कृतः अत एव अस्माकं ऋषीणां वचनम् एव प्रमाणमस्ति तदनुरोधेनैव फलादेशः घटते मध्ये मध्ये इदानीं प्लूटो ग्रहः अस्ति ग्रहः अस्ति भवत् सर्वं जातं पुनः कथयति ओहो तत्र तथा नास्ति ग्रहत्वं नास्ति यथा वैज्ञानिकाः भवतु नाम बहु चिन्तयन्ति बहु अन्वेषयन्ति ते किन्तु अस्माकं ऋषयः तु मन्त्रद्रष्टारः आसन् अप्रत्यक्ष द्रष्टारः आसन् तथा तेषां यत् चिन्तनमस्ति अत एव प्राक्तनं यत् उच्च फलादेशकथनमस्ति तदेव अस्माभिः ग्राह्यम् एवम् अनुपालनीयं न तु मध्ये मध्ये यदा यदा आगच्छन्ति वैज्ञानिकाः एवं परिवर्तनं करोतु एवं न भवति भो अस्तु मम एकः संशयः तत्र युद्धविचारे सामान्यतः दक्षिणादिक्स्थः ग्रहः विजयं प्राप्नोति इति अस्ति तत्र कारणं पृथिव्याः समीपे सः भवति इति किन्तु शुक्रः उत्तरदिक्स्थः अपि जयं प्राप्नोति इत्यत्र किं कारणम् उदक्स्थो दक्षिणस्थो वा भार्गवो प्रायशो जयी प्रायशः जयी
एवं अस्ति इति तु अस्माकं ऋषीणां चिन्तनम् एव अस्ति प्रमाणं तत्र पृथक्तया किमपि वक्तुम् अथवा कुत्रापि लिखितं नास्ति जतः भगवता सूर्येण स्पष्टं कथितं जो उदक्स्थो दक्षिणस्थो भार्गवः प्रायशः जयी प्रायशः स बलि भवत्येव अर्थात युद्धा युद्धबलं तस्यैव भवति यदि चेत् शुक्रेण सह कश्चित् ग्रह आगच्छति तदा युद्धं जातं त कः विजयी भवति तत्र शुक्र एव भवति सामान्य नियमः अस्ति यत् उत्तर जतः तत्र केशवी जातक पद्धतौ स्पष्टं लिखितमस्ति यत् उत्तरदिशि यः ग्रहः अस्ति तस्य षड्बलैक्यं यत् अस्ति तत्र योजनीयं युद्धबलं तत्र उत्तरदिक्स्थे ग्रहे न तु दक्षिणदिक्स्थे तत्र वियोजनीयम् एवं जातः एवं तत्र स्पष्टं बलम् आगच्छति तत्र वचनम् एव तत्रापि प्रमाणम् अवगन्तव्यम् तथा शुक्रः महान् बिम्बात्मकः ग्रहः अस्ति नहि यत् एवं वक्तुं शक्यते यत् अह महान् ग्रहः अस्ति बिम्बं तत्र बृहदस्ति एवमपि नास्ति किन्तु तत्र प्रायः शुक्रस्य अत्र अत एव शुक्रस्य नैसर्गिकं बलं तथैव अस्ति अधिकम् अस्ति अस्तु अस्तु धन्यवादाः एतावता अत्र सर्वेपि वाक्यार्थः सम्पन्नाः आध्यक्ष्यवचनमपि सञ्जातम् आध्यक्षवचने तु अस्माकं ये विद्वांसः सन्ति तत्र सर्वेपि स्वस्वशास्त्रनिष्णाताः सन्ति सर्वेषां तथैव वाक्यार्थप्रस्तुतिः जाता अस्ति अतः ते सर्वेपि अभिनन्दनीयाः सन्ति एवमेव अस्माकं परिसरस्य किं तत्र परिसरस्य कृते एते वरदानुभूताः भवन्तु इत्येव आशास्महे वयं तादृशाः सर्वेषु सौहार्दभावं प्रकटयन्तः अस्माकं निदेशकवर्याः अद्य यद्यपि तेषां बहूनि कार्याणि सन्ति तथापि अद्य वाक्यार्थपरिषदः तत्र सभा आयोजयिष्यते इति यदा उक्तं तदा अहं तत्र भवामि आध्यक्ष्यं वहामि इति अङ्गीकृतवन्तः अत्र उपस्थाय वाक्यार्थमपि तत्र प्रस्तुत्य अनुगृहीतवन्तः अतः तेभ्यः अवसरेऽस्मिन् धन्यवादान् आविष्करोमि अतः तत्र सह निदेशकाः एवं परिषदः परामर्शकाः सम्प्रार्थ्यन्ते आचार्याः चन्द्रकान्तभट्टवर्याः उपायनं फलञ्च प्रदाय धन्यताम् आविष्कुर्वन्तु इति एवं मीमांसा विषये स्वकीयान् वाक्यार्थान् उपस्थापितवन्तः आचार्याः तत्र मीमांसा विद्याशाखीयाः डाक्टर् वेङ्कटेशताताचार्यवर्याः अतः तेभ्यः अपि अवसरेऽस्मिन् कृतज्ञताम् आविष्करोमि निदेशकवर्याः सम्प्रार्थ्यन्ते फलप्रदानेन एवम् उपायनप्रदानेन धन्यताम् आविष्कुर्वन्तु इति एवं व्याकरणशास्त्रे तत्रापि विशिष्य नूतनः कश्चन विचारः सङ्गणकसम्बद्धः यथा स्यात् तथा वाक्यार्थस्य उपस्थापनं तादृशस्य विचारस्य विषये वाक्यार्थस्य उपस्थापनं कृतवत्यः डाक्टर् शिवकुमारी काटूरीवर्याः अतः ताभ्यः अपि कृतज्ञतां निवेदयामि एवं ज्योतिषे कालमानविषये वाक्यार्थं प्रस्तुतवन्तः डाक्टर् ब्रिजेश पाठकवर्याः अतः तेभ्यः अपि धन्यवादाः एवं सभायामस्यां सहनिदेशकवर्याः उपस्थिताः सन्ति आचार्याः चन्द्रकान्तभट्टवर्याः एवम् अन्ये च प्राध्यापकाः सन्ति संयोजकाः वर्तन्ते आचार्यः गणेश ईश्वरभट्टवर्याः यद्यपि अयं सन्धिकालः कार्यदिवसस्य विरामदिवसस्य च सन्धिकालः अतः तथा सन्धिकालः अस्ति
तथापि यदि अधिवेशनं न क्रियते तर्हि उचितं न भवति इति मत्वा संधिकाले एव इदम् अधिवेशनं स्थापितमस्ति। तथापि तत्र बहवः अध्यापकाः बहुत्व संपादनार्थं पर्याप्ताः अध्यापकाः उपस्थिताः वर्तन्ते, छात्राश्च उपस्थिताः सन्ति। इतः परं सर्वे प्राध्यापकाः प्रार्थ्यन्ते यथा तत्र आचार्यस्तरीयाः ये अर्हाः छात्राः सन्ति तानत्र प्रेषयन्तु, उद्बोधयन्तु, अस्य उपयोगं स्वीकुर्वन्तु इति उद्बोधयन्तु इति प्रार्थ्यन्ते। एवम् अध्यापकाश्च प्रार्थ्यन्ते यदि भवन्तः अत्र तत्र उपस्थिताः भवन्ति तर्हि अधिवेशनस्य शोभा वर्धते, तस्मात् कारणात् भवन्तः अपि सम्प्रार्थ्यन्ते अग्रिम अधिवेशनेषु भवताम् उपस्थितिः अत्र भवेदिति। एतावता अत्र सभायाः अस्याः समापनं भवति। शान्तिमन्त्रेण सभां समापनं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।